राजोवाच यथेतामैश्वरीं मायां दुस्तरामकृतात्मभिः तरन्त्यञ्जस्थूलधियो महर्ष इदमुच्यतां। प्रबुद्ध उवाच कर्मण्यारम्भमाणानां दुःखहेत्यै सुखाय च पश्येतापाकविप्रासं मिथुनीचारिणां नृणां नित्यार्दितेन द्वित्तेन दुर्भेनात्ममृत्युना गृहापत्यात्मपशुभिः कापीतिः साधितश्चलेः। एवं लोकं परं विद्या नश्वरं कर्म निर्मितं सतुल्यातिशयध्वंसं यथा मण्डलवर्तिनां। तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमं शाब्दे परे च निष्णातं ब्रह्माण्योपशमाश्रयम्। तत्र भागवतान् धर्मान् शिक्षेत गुर्वात्मदैवतः अमाययानुवृत्त्यायै तुष्येदात्मात्मदो हरिः सर्वतो मनसो संग माधो संगं च साधुषु दयां मैत्रीं प्रश्रयं च भूतेष्वद्धा यथोचितं शौचं तपस्तितिक्षां च मौनं स्वाध्यायमार्जवं ब्रह्मचर्यमहिंसा च समत्वं द्वन्द्वसंज्ञयोः सर्वत्रामेश्वरान्वीक्षां कैवल्यमनिकेततां विविक्तचिरवसनं सन्तोषं येन केनचित् श्रद्धां भागवते शास्त्रे निन्दामन्यत्र चापिः मनोवाकर्मदण्डं च सत्यं समदमावपे श्रवणं कीर्तनं ध्यानं हरेरद्भूतकर्मणः जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम् इष्टं दत्तं तपोजप्तं वृत्तं यच्चात्मनः प्रियं दारान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम् एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदं परिचर्यां शोभयत्र महत्सु निषु साधुषु परम्परानुकथनं पावनं भगवद्यशः स्थितो रतिर्मिथस्तुष्टिर्निवृत्तिस्मृर्थ आत्मनः स्मरन्तः स्मारयन्तश्च मिथो घोघहरं हरिं भक्त्या सञ्जातया भक्त्या बिभ्रत्युत्पुलकां तनुं क्वचित् रुदन्त्यच्युतचिन्तया क्वचित् धसन्ति नन्दन्ति वदन्त्यलौकिका नृत्यन्ति गायन्त्यनुशीलयत्यजं भवन्ति तूष्णीं परमेत्य निर्वृताः इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्थया नारायणपरो माया मञ्जस्तरति दुस्तरां। राजोवाच नारायणाभिधानस्य ब्रह्मणः परमात्मनः निष्ठामर्हति नो वक्तुं यूयं हि ब्रह्मवित्तमाः। पिप्लायन उवाच स्थित्यद्भुवत्प्रलयहेतुरहेतुरस्य यत्स्वप्नजागरसुसुप्तिषु यद्बहिश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तदवेहि परं नरेन्द्र नेतन्मनो विशति वागुतचक्षुरात्मा प्राणेन्द्रियाणि च यथा नलमर्चिसहस्वा शब्दोऽपि बोधनिषेधतयात्ममूलम् अर्थोक्तमाह यदृतेन निषेधसिद्धिः सत्त्वं रजस्तम इति त्रिविधेकमादो सूत्रं महान्हमिति प्रवदन्ति जीवं ज्ञानक्रियार्थफलरूपतयोरुशक्ति ब्रह्मैव भाति सदसच्च तयो परं यत् नात्मा जजान्न न मरिष्यति नैद्धतौसौ न क्षीयते सवनविद्व्यभिचारिणां हि सर्वत्र शाश्वतनपायुपलब्धिमात्रं प्राणो यथेन्द्रियबलेन विकल्पितं सत् अण्डेषु पेषु श्रुतरोस्वनितिश्चितेषु प्राणो हि जीवमुपधावति तत्र तत्र सन्ने यदिन्द्रियगणे हमि चास्त्रसुप्ते कूटस्थ आशयमृते तदनुस्मृतिर्न यर्ह्यब्जनाभचरणे शनयोरुभक्त्या चेतो मलानि विधमेदगुणकर्मजानि तस्मिन् विशुद्ध उपलभ्यत आत्मतत्त्वं साक्षात् यथा मलदृशो सवित्रे प्रकाश
राजोवाच कर्मयोगं वदत नः पुरुषो येन संस्कृतः विधूयेहासु कर्माणि नैष्कर्म्यं विन्दते परम् एवं प्रश्नमिषीन् पूर्वं पृच्छं पितुरन्तिके नाब्रुवन् ब्रह्मणः पुत्रास्तत्र कारणमुच्यताम् आविर्होत्र उवाच कर्मा कर्म विकर्मेति वेदवादो न लौकिकः वेदस्य चेश्वरात्मात्वात् तत्र मुह्यन्ति सूरयः परोक्षवादो वेदोऽयं बालानाम् अनुशासनं कर्म मोक्षाय कर्माणि विधत्ते यद्गदं यथा नाचरेत्यस्तु वेदोक्तं स्वयमज्ञो जितेन्द्रियः विकर्मणाय धर्मेण मृत्योर्मृत्युमुपैति सः वेदोक्तमेव कुर्वाणो निसङ्गोऽर्पतिमेश्वरे नैष्कर्म्यां लभते सिद्धिं रोचनार्थं फलश्रुतिः य आशोहृदग्रन्थिं निजिर्हीषु परमात्मनः विधिनोपचरेद्देवं तन्त्रोक्तेन च केशवं लब्धानुग्रह आचार्यात् तेन सन्दर्शितागमः महापुरुषमभ्यर्चेन् मूर्त्याभिमतयात्मनः शुचिः सम्मुखमासीनः प्रणसंयमनादिभिः पिण्डं विशोध्य सन्न्यास कृतरक्षोर्चयेद्धरिम् आचादो हृदये चापि यथा लब्धोपचारके द्रव्यक्षित्यामलिङ्गानि निष्पाद्य प्रोक्ष्य चासनम् पाद्यादीनमुकल्प्याथ सन्निधाप्य समाहितः हृदादिभिः कृतन्यास मूलमन्त्रेण चार्चयेत् साङ्गोपाङ्गं सपार्षदां तां तां मूर्तिं स्वमन्त्रतः पाद्यार्घाचमनीयाद्यः स्नानवासोऽपि भूषणेः गन्धमाल्याक्षतस्त्रेभिर्धूपदीपोपहारकैः साङ्गं सम्पूज्य विधिवत् स्तवैः स्तुत्वा नमेद्धरिम् आत्मानं तन्मयं ध्यानन् मूर्तिं सम्पूजयेद्धरे शेषमाधाय शिरसि स्वाधाम्ना युध्वा सत्कृतम् एवमन्यर्कतो यादावतिथो हृदये च यः यजतीश्वरमात्मानम् अचिरान्मुच्यते हि सः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। राजोवाच यानि यानि हि कर्माणि यद्येह स्वच्छन्दजन्मभिः चक्रे करोति कर्ता वा हरिस्तानि ब्रुवन्तु नः। द्रुमिल उवाच यो वा अनन्तस्य गुणानन्ता ननुक्रमिष्यन् स तु बालबुद्धिः रजांसि भूमिर्गणयेत् कथञ्चित् कालेन नैवाखिलशक्तिधाम्नः भूतेर्यदा पञ्चभिरात्मसृष्टेः पुरं विराजं विरचय्य तस्मिन् स्वांशेन विष्ट पुरुषाभिधान मवाप नारायण आदिदेवः यत्काय एष भुवनत्रयसन्निवेशो यस्येन्द्रियैस्तनुभृतामभुवेन्द्रियाणि ज्ञानं स्वतः स्वसनतो बलमोज इह सत्त्वादिभिः स्थिलतयोद्भव आदिकर्ता आदाभूच्छतदिते रजसास्य सर्गे विष्णुः स्थितो क्रतुपतिर्द्विजधर्मसेतुः रुद्रोऽप्ययाय तमसा पुरुषः स आद्य इत्युद्भवस्थिलतिलया सततं प्रजासु धर्मस्य दक्षदुहितिर्यजनिष्ठमूर्त्यां नारायणो नरऋषिप्रवरः प्रशान्त नैष्कर्म्यलक्षणमुवाच चचारकर्म योऽद्यापि चास्तऋषिवर्यनिसेविताङ्घ्रे इन्द्रो विशङ्क्य मम धाम विजृक्षतीति कामं न्ययुङ्क्तसगणं सबदुर्युपाख्यं गत्वाप्सरो गणवसन्तसुमन्दवातेः स्त्रीप्रेक्षणे सुभिरविध्यत तन्महिज्ञः विज्ञाय शक्तकृतमक्रममादिदेवः प्राह प्रहस्य गतविस्मय एजमानान्
मां भैष्टभो मदनमारुतदेववध्वो गृह्णीतनो बलिमशून्यमिमं कुरुध्वम् इत्थं ब्रुवत्यभयदे नरदेवदेवः सप्रीडनं रशिरसः सघृणं तमूचुः नेतद्विभो त्वयि परे विकृते विचित्रम् स्वारामधीरनिकरानतपादपद्मे त्वां सेवतां सुरकृता बहवोऽन्तराया स्वौकौ विलङ्घ्य परमं व्रजतां पदं ते नान्यस्य बर्हिषि बलिन ददतः स्वभागान् धत्ते पदं त्वमविदायतिमिघ्नमूर्ध्नि क्षोत्रित्रिकालगुणमारुतजैवशेषन् यानस्मानपारजलधि न दतीर्य केचित् क्रोधस्य यान्ति विफलस्य वशं पदेगो मज्जन्ति दुश्चरतपश्च वृथो सृजन्ति इति प्रगृह्णतां तेषां स्त्रियोऽत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां स्वर्चितः कुर्वतिर्विभु ते देवानुचरा दृष्ट्वा स्त्रियः श्रीरिव रूपिणीः गन्धेन मुमुहुस्तासां रूपोदार्यहत स्त्रियः तानाह देवदेवेशः प्राणतान् प्रहसन्निव आसामेकतमां वृङ्ध्वं सवर्णां स्वर्णभूषणाम् ओमित्यादेशमादाय नत्वा तं सुरवन्दिनः उर्वशीमप्सरः श्रेष्ठां पुरस्कृत्य दिवं जयुः इन्द्रायानम्य सदसि शृण्वतां त्रिदिवौकसाम् ऊर्चुनारायणबलं सक्रस्तत्रास विस्मितः हंसस्वरूप्य वददच्युत आत्मयोगं दत्तः कुमार ऋषभ भगवान् पितानः विष्णु शिवाय जगतां कलयावतीर्णस्तेनाहृता मधुविधा श्रुतयो हयास्ये गुप्तोऽप्यये मनुरिलोषधयश्च मात्से क्रोडे हतोदिति ज उद्धरताम्भसक्ष्माम् कौर्मे धृतोद्रिरमृतोन्मथने स्वपृष्ठे ग्राहात् प्रपन्नमिभराजममुच्चदार्ताम् संस्तून्वतोऽब्धिपतिताच्छ्रमणान् ऋषीश्च शक्रं च वृत्रवधस्तस्तमसे प्रविष्टम् देवस्त्रियो सुरगृहे पिहिता अनाथ जग्ने सुरेन्द्रमभयाय सतां निसिंहे देवासुरे युधि च दैत्यपतिं सुरार्थे हत्वान्तरेषु भुवनान्यददात् कलाभिः भूत्वाथवा मन इमां महरद बलेक्ष्मां याञ्चाच्छलेन समदाददिते सुतेभ्यः निक्षत्रियामकृतगां च त्रिहत्सप्तकृत्वो रामस्तु हैकुलाप्यय भार्गवाग्निः सौप्तिं बभन्द दशवक्त्रमहंसलङ्कं सीतापतिर्जयति लोकमलग्नकीर्तिः भूमिर्भरावतरणा यद्दुस्वजन्मा जातः करिष्यति सुरैरपि दुष्कराणि वातिर्विमोहयति यज्ञकृतो तदर्हान् शूद्रान् कलो क्षितिभुजोऽन्यः निष्यदन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः भूरीणि भूरि यशसो वर्णितानि महाभुज इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् 11 स्कन्धे 4थोऽध्यायः। अथ 5मोऽध्यायः। राजोवाच भगवन्तं हरिं प्रायो न भजन्त्यात्मवित्तमाः तेषामशान्तकामानां का निष्ठा विजितात्मनां। चमस उवाच मुखबाहुरुपादेभ्यः पुरुषाशेषमे सह चत्वारो जग्गिरे वर्णा गुणैर्विप्रायदयः पृथक् य एषां पुरुषं साक्षात् मप्रभवमीश्वरं न भजन्त्यवजानन्ति स्थानात् भ्रष्टः पतन्त्यधः। दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयश्चैव तेऽनुकम्प्या भवादृशाम्
विप्रो जाजन्यवैश्यो च हरे प्राप्ता पदान्तिकम् श्रोतेन जन्मनाथापि मुह्यन्त्याप्नायवादिनः कर्मण्यको विदस्तब्धा मूर्खा पण्डितमानिनः वदन्ति चाटुकान् मूढा यया माधव्यागिरोत्सुकाः रजसा घोरसङ्कल्पा कामुका अहिमन्यवः दाम्भिकामानिनः पापा विहसन्त्यच्युतप्रियान् वदन्ति तेऽन्योन्यमुपासितस्त्रियो गृहेषु मैथुन्यपरेषु चाशिषः यजन्त्यशिष्टान्न विधानदक्षिणं वृत्यै परं घ्नन्ति पशून् तदद्विदः श्रिया विभूत्याभिजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा जातस्मयेनान्ददधीयः सहेश्वरान् सतो वमयन्ति हरे प्रियान् खलाः सर्वेषु स्वस्वतनुभृत्स्वस्थितं यथा खमात्मानमभीष्टमीश्वरं वेदोपगीतं च न शृण्वते बुधा मनोरथानां प्रवदन्ति वार्तया लोके व्यवायामि समद्य सेवया नित्यास्तु जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विहाय यज्ञ सुराग्रहेरासु निवृत्तिरिष्टा धनं च धर्मैकफलं यतो वै ज्ञानं स विज्ञानमनुप्रशान्ते गृहेषु युज्यन्ति कलेबरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यं यद्घ्राणभक्षो विहितः सुराया तथा परोरालभनं न हिंसा एवं व्यवायः प्रजया नरत्या इमं विशुद्धं न विदुः स्वधर्मम् ये त्वन्नेवं विदो सन्तः स्तब्धा सदभिमानिनः पशून् द्रुह्यन्ति विस्त्रब्धा प्रेत्यखादन्ति ते च तान् द्विषन्तः परकायेषु स्वात्मानं हरिमीश्वरं मृतकेशानुबन्धेऽस्मिन् बद्धस्नेहा पतन्त्यधः ये कैवल्यसम्प्राप्ता ये चातीताश्च मूढताम् त्रैवर्गिकाय क्षणिका आत्मानं घातयन्ति ते एतत् आत्महनो शान्ता अज्ञाने ज्ञानमानिनः सीदन्त्यकृतकृत्या वै कालध्वस्तमनोरथाः हित्वात्याया सरचिता गृहापत्यस्तु हृच्छ्रियः तमो विशन्त्यनिच्छन्त वासुदेवपराङ्मुखाः राजोवाच कस्मिन् काले स भगवान् किं वर्णः कीदृशो निभिः नाम्ना वाकेन विधिना पूज्यते तदिहोच्यताम् करभाजन उवाच कृतं त्रेता द्वापरं च कलिरित्येषु केशवः नानावर्णाभिधाकारो नानेव विधिनिज्यते कृते शुक्लचतुर्बाहुर्जटिलो वल्कलाम्बरः कृष्णाजिनोपवीताक्षान् बिभ्रद्दण्डकमण्डलो मनुष्यास्तु तदा शान्ता निर्वैरासो हृदः समाः यजन्ते तपसा देवं शमेन च दमेन च हंसा सुपर्णो वैकुण्ठो धर्मो योगेश्वरो मलः ईश्वर पुरुषो व्यक्तः परमात्मेति गीयते त्रेतायां रक्तवर्णोऽसौ चतुर्बाहुस्त्रिमेखलः हिरण्यकेशस्त्रयात्मा शुश्रूषो वाद्युपलक्षणः तं तदा मनुजा देवं सर्वदेवमयं हरिं यजन्ते विद्यया त्रय्या धर्मिष्ठा ब्रह्मवादिनः विष्णुर्यज्ञः कृष्णिगर्भः सर्वदेव उरुक्रमः विशाखपिर्यजन्तश्च उरुगाय इतीज्यते द्वापरे भगवान् छयामः पीतवासा निजायुधः श्रीवत्सादिभिरङ्कैश्च लक्ष्मणे रूपलक्षितः तं तदा पुरुषं मर्त्या महाराजोपलक्षणं यजन्ते वेदतन्त्राभ्यां परं जिज्ञासवो नृप नमस्ते वासुदेवाय नमः सङ्कर्षणाय च प्रद्युम्नाय निरुद्धाय तुभ्यं भगवते नमः नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति द्वापर उर्वीश स्तुवन्ति जगदीश्वरं नानातन्त्रविधानेन कलावापि यथा शृणु कृष्णवर्णं त्रिषा कृष्णं
साङ्गोपाङ्गस्त्रपार्षदम् यज्ञ संकीर्तन प्रायर्यजन्ते हि सुमेधसः ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिववीरेञ्चनुतं शरण्यं प्रेत्यातिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम् त्यक्त्वा सुदुत्यजसुरेसितराजलक्ष्मीं धर्मिष्ठ आर्यवचसा यदगादरण्यं मायामृगं दयितयेप्सितमन्वधावत् वन्दे महापुरुषते चरणारविन्दम् एवं युगानुरूपाभ्यां भगवान् युगवर्तभिः मने जयरिज्यते राजन् श्रेयसामीश्वरो हरिः कलिं सभाजयन्त्यार्या गुणाज्ञाः सरभागिनः यत्र संकीर्तनैनेव सर्वः स्वार्थोऽभिलभ्यते न यतः परमो लाभो देहिनां भ्राम्यतामिः यतो विन्देत परमां शान्तिं नश्यति संसृतिः कृतादीषु प्रजा राजन् कलाभिच्छन्ति सम्भवम् कलो खलो भविष्यन्ते नारायणपरायणाः क्वचित् क्वचिन् महाराजा द्रविडेषु च भूरिशः ताम्रपर्णी नदी यत्र कृतमालापयस्विनी कावेरी च महापुण्या प्रातीची च महानदी ये पिबन्ति जलं तासां मनुजा मनुजेश्वर प्रायो भक्ता भगवते वासुदेवमलाशयाः देवर्षि भूताप्तनृणां पितॄणां न किङ्करो नायमृणी च राजन् सर्वात्मनाय शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तं स्वपादमूलं भजतः प्रियस्य त्यक्तान्यभावस्य हरिपरेशः विकर्म यच्चोत्पतितं कथञ्चित् धुनोति सर्वं हृदि सन्निविष्टः नारद उवाच धर्मान् भागवतानीथं श्रुत्वाथ मिथिलेश्वरः जायन्ते यान् मुनीन् प्रीतः सोपाध्यायो यः पूजयात् ततोऽन्तर्दधिरे सिद्धः सर्वलोकस्य पश्यतः राजा धर्मानुपातिष्ठन् न वाप परमां गतिम् त्वमप्येतान् महाभागा धर्मान् भागवतात् श्रुतान् आस्थितः श्रद्धया युक्तो निसङ्गो यास्यसे परम् युवयोः खलु दम्पत्योर्यशसा पूरितं जगत् पुत्रतामगमद्यद्वां भगवानीश्वरो हरे दर्शनालिङ्गनालापः शयनासनभोजने आत्मा वां पावितः कृष्णे पुत्रस्नेहं प्रकुर्वतोः वैरेणयं नृपतयः शिशुपालपौण्ड्र शाल्वादयो गतिविलासविलोकनाद्यः ध्यायन्त आकृतधियः शयनासनादौ तत्साम्यमापुरनुरक्तधियां पुनः किं मापत्य बुद्धिमत्कृथा कृष्णे सर्वात्मनीश्वरे मायामनुष्य भावेन गूढेश्वर्ये परेभ्यये भूभारासुरराजन्य हन्तवे गुप्तये सताम् अवतीर्णस्य निवृत्य यशो लोके वितन्यते श्रीशुक उवाच एतच्छ्रुत्वा महाभागो वसुदेवोऽति विस्मितः देवकी च महाभागा जहतुर्मोहमात्मनः इतिहासमिमं पुण्यं धारयेत्य समाहितः सावधूयेह शमलं ब्रह्म भूयाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् 11 स्कन्धे 5मोऽध्यायः। अथ 6ठोऽध्यायः। श्रीशुक उवाच अथ ब्रह्मत्मजैर्देवः प्रजेशैरावृतोऽभ्यगात् भवश्च भूतभव्येशो ययो भूतगणैर्वृतः इन्दो मरुद्भिर्भगवान् आदित्यावशनोऽश्विनो ऋभवोऽङ्गिरसो रुद्रा विश्वे साध्याश्च देवताः गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यकाः ऋषयः पितरश्चैव सविद्याधर किन्नराः
द्वारकामुपसञ्जग्मुः सर्वे कृष्णदिदिक्षवः वपसायेन भगवान् नरलोकमनोरमः यशोवितेन लोकेषु सर्वलोकमलापः तस्यां विभ्राजमानायां समृद्धायां महर्दिभिः व्याचक्षता वितिप्ताक्षा कृष्णमद्भुतदर्शनम् स्वर्गोद्यानोपगेल्मार्ये छादयन्तो यदुत्तमम् गिर्भिश्चित्रपदार्थाभिस्तुष्टुभुर्जगदीश्वरम् देवा ऊचुः न तस्मते नाथ पदारविन्दम् बुद्धिन्द्रिपाणामनवोचवोभिः यच्चिन्तयेन्तर्हृदि भावयुक्ते मुमुक्षुभिः कर्ममयोरुपाशात् त्वं माययाति गुण आत्मनि विदुर्विभाव्यं व्यक्तं सृजस्य वसि लुम्पति तद्गुणस्थः नैतिर्भवानजित कर्मभिरज्यते वै यत्स्वे सुखे व्यवहितेभिरतोऽपि न वद्यः शुद्धिर्नृणां न तु ततेद्य दुराशयानां विद्याश्रुताध्ययनदा न तपः क्रियाभिः तत्त्वात्मना निषभते यशसि प्रविद्ध स छद्दया श्रवणसंहृतया यथा स्यात् श्यानस्तवाङ्घ्रिरशुभाशय धूमकेतुः क्षेमायनो नुभिनिराद्र हृदोह्यमानः यः सात्वतः समविभूतय आत्मवद्भिर्व्यूहैर्जितः सवनशः स्वरतिक्रमाय यश्चिन्तयते प्रणयतप्राणिभिरध्वराग्रो त्रय्यानिरुक्तविधिनेश हविर्गृहीत्वा अध्यात्मयोग उत योगिभिरात्ममायां जिज्ञासुभिः परमभागवतः परिष्टः पर्युष्टया तव विभो वनमालयेयं संस्पर्धनी भगवती प्रतिपत्निवच्छ्रीः यः सुप्रणीतमयूहारहणमाद्ददन्नो भूयात् सदाङ्घ्रिशुभाशय धूमकेतुः केतुस्त्रिविक्रमयुतपस्त्रि पतात्पताको यस्ते भयाभयकरो सुरदेव चम्वोः स्वर्गाय साधुसुखले स्वितदराय भूमन् पादः पुनातु भगवन् भजतामघं नः नश्योतगाव इव यस्य वशे भवन्ति ब्रह्मादयास्तु निभृतो मिथुरज्यमानाः कालस्य ते प्रकृतिपूरुषयोः परस्य शम्नस्तनोतु चरणः पुरुषोत्तमस्य अस्यासि हेतुहृदयस्थितिसंयमाना मव्यक्तजीवमहतामपि कालमाहुः सोऽयं तृणाभिर्खिलापचये प्रवृत्तः कालो गभीररय उत्तमपूरुषस्त्वम् त्वत्तः पुमानसमधिगम्य यया स्ववीर्यं धत्ते महान्तमिव गर्भग्नमोघवीर्यः सोऽयं तया नुगत आत्मन आण्डकोशं हैमं ससर्ज बहिरावरणैर्रूपेतं तत्तस्थुखश्च जगदश्च भवानधीशो यन्माययोत्थगुणविक्रिययो पनीतान् अर्थाञ्जुसन्नपि ऋषिकपतेन लिप्तो येन्ये स्वतः परिहितादपि बिभ्यति स्म स्मायावलोकलवदर्शितभावहारी भ्रूमण्डलप्रहितसौरतमन्त्रसौण्डेः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैर् यस्येन्द्रियं विमतितुं कर्णेर्न विभ्यस्तवाम मृतकथो ददवहा त्रिलोक्यः पादावनेज सरितः समलानि हन्तुम् आनुश्रवं श्रुतिभिरङ्ग्रिजमङ्गसङ्गे तीर्थद्वयं शुचिसदस्त उपस्पृशन्ते बादारायणिरुवाच इत्यभिष्टूय विबुधे शेष शतधृतिर्हरिम् अभ्यभाषत गोविन्द प्रणयाम्बरमाश्रितः ब्रह्मोवाच भूमिर्भारावताराय पुरा विज्ञापितः प्रभो त्वमस्माभिरशेषामन् तथैवोपपवादितं धर्मश्च स्थापितः सत्सु सत्यसन्धेषु वै त्वया कीर्तिश्च दिक्षु विक्षिप्ता सर्वलोकमलापः अवतीर्य यदुर्वञ्चे बिभ्रद्रूपमनुत्तमं कर्माण्युत्तामवित्तानि हिताय जगतो कृताः यानि ते चरितानीशा मनुष्या साधवः खलु शृण्वन्तः कीर्तयन्तश्च तरिष्यन्त्यञ्जसा तमः यदुवंशेऽवतीर्णस्य भवतः पुरुषोत्तम शरच्छतं व्यतीयाय पञ्चविंशाधिकं प्रभो नाधुना तेऽखिलाधारा देवकार्यावशेषितं कुलं च विप्रशापेन नष्टप्रायामभूदिदं ततः स्वधाम परमं विशस्व यदि मन्यसे सा लोकान् लोकपालान्नः पायि वैकुण्ठकिङ्करान् श्रीभगवानुवाच अवधारिते मे तन्मे यत्थाय विबुधेश्वर
कृतं वः कार्यमखिलं भूमिरभारोऽवतारितः तदिदं यावद्कुलं वीर्यशौर्यश्रितोद्धमं लोकं जिघ्रीक्षतुर्धं मे बले एव महाण्डवः यद्य संहृत्य दृप्तानां यदूनां विपुलं कुलं गन्ताश्मनेन लोकोऽयम् उद्वलेन विनङ्क्षति इदानीं नाश आरब्धः कुलस्य द्विजशापतः यास्यामि भवनं ब्रह्मन् नेतदन्ते दवानघ श्रीशुक उवाच इत्युक्तो लोकनाथेन स्वयंभू प्रणिपत्यतं सह देवगणैर्देवः स्वधामा समपद्यत अथ तस्यां महोत्पातं द्वारवत्यां समुत्थितान् विलोक्य भगवानाः यदुवृद्धान् समागतान् श्रीभगवानुवाच एते वै सुमहोत्पाता व्युत्तिष्ठन्तीह सर्वतः शापश्च नः कुलस्यासीत् ब्राह्मणेभ्यो दुरत्ययः न वस्तव्यमिहास्माभिर्जिजीविषुर्भ्यार्यकाः प्रभासं सुमहत्पुण्यं यस्यामोद्देव्यमाचिरम् यत्र स्नात्वा दक्षशापात् गृहीतो यक्ष्मणोद्दुराट् विमुक्तः किल्बिषात्सद्यो भेजे भूयः कलोदयम् वयं च तस्मिन्नालुप्य तर्पयित्वा पितॄन्सुरान् भोजयित्वोषिजो विप्रान् नानागुणवतान् धसा तेषु दानानि पात्रेषु श्रद्धयोक्ता महान्ति वै द्विजीनानि तरिष्यामो दाननोभिर्वाणवं श्रीशुक उवाच एवं भगवतादिष्टा यादवः कुलनन्दन गन्तुं कृतधियस्तीर्थं स्यन्दनान् समयुयुजन् तन्निरीक्षोद्धवो राजन् श्रुत्वा भगवतोदितं दृष्ट्वा रिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विवक्ते उपसंगम्य जगतामीश्वरेश्वरं प्रणम्य शिरसापादौ प्राञ्जलिस्तमभाषत उद्धव उवाच देवदेवेश योगेश पुण्यश्रवणकीर्तन संहृत्येतदकुलं नूनं लोकं सन्त्यक्षते भवान् विप्रशापं समर्थोऽपि प्रत्यहन्नयदुश्वरः नाहं तवाङ्घ्रिकमलं क्षणार्धमपि केशव त्यक्तुं समुत्सहेनाथ स्वधामानयमामपि तव्विक्रीडितं कृष्ण नृणां परमङ्गलं कर्णपीयो समास्वाद्य त्यजन्त्यस्पृहं जनः शय्यासनाटनस्थान स्नानाकीडाशयादिषु कथं त्वं प्रियमात्मानं भयं भक्त्या यजेमहि त्वयोपभुक्तसद्गन्ध वासोऽलङ्कारचर्चिताः उच्छिष्टभोजिनो दासा तव मायां जयेमहि वातरशनाय ऋषयः श्रमण ऊर्ध्वमन्थिनः ब्रह्माख्यं धाम ते यान्ति शान्तः सन्न्यासिनो मलाः वयं तु महायोगिन् भ्रमन्तः कर्मवर्त्मसु त्वद्वार्तया तरिष्याम तावक्यद्वस्तरं तमः स्मरन्तः कीर्तयन्तस्ते कृतानि गदितानि च गत्यस्मिते क्षणक्षेली यन्ने लोकविडम्बनं श्रीशुक उवाच एवं विज्ञापितो राजन् भगवान् देवकीसुतः एकान्तिनं प्रियं भृत्य मुद्धवं समभाषत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे षष्ठोऽध्यायः अथ सप्तमोऽध्यायः श्रीभगवानुवाच यदर्थात् महाभाग तच्चिकीर्षत्तमेव मे ब्रह्म भवो लोकपालः स्वर्वासं मेऽभिकाङ्क्षिणः मया निष्पादितं ह्यत्र देवकार्यमशेषतः यदर्थमवतीर्णोः मनुष्येण ब्रह्मणार्थितः कुलं मे शापनिर्दग्धं नक्ष्यन्त्यन्दोऽन्यविग्रहात् समुद्रः सप्तमेधेयतां पुरीं च प्लावयिष्यति यर्हेवायं मया तत्तो लोकोऽयं नष्टमङ्गलः भविष्यत्यचिरासाधो कलीनापनिराकृतः न वस्तव्यं त्वयैवेह मया तक्ते महीतले जनो धर्मरुचिर्भद्र भविष्यति खलो युगे त्वं तु सर्वं परित्यज्य स्नेहं स्वजन्मबन्धुषु मय्यावेश्य मनः सम्यक् समदृग्गा विचरस्वगाम् यदिदं मनसा वाचा चक्षुर्भ्यां श्रवणादिभिः नश्वरं गृह्यमाणं च विद्धि माया मनोमयम् पञ्चयुक्तस्य नानर्थो भ्रमस गुणदोषभाक् कर्म कर्म विकर्मेति गुणदोषधियोभिधा तस्माद्युक्तेन्द्रियागामो युक्तचित् इदं जगत् आत्मनीक्षक्ष वित्तत्तम् आत्मानं मय्यधीश्वरे ज्ञान संयुक्त आत्मभूतः शरीरिणाम् आत्मानुभवतु दुष्टात्मा नान्तरायेरविन्नशे दोषबुद्धो भयातीतो निषेधान्न निवर्तते गुणबुद्ध्या च विहितं न करोति यथार्थभकः
सर्वभूतसुहिच्छान्तो ज्ञानविज्ञाननिश्चयः पश्यन् पदात्मकं विश्वं न विपद्येत वै पुनः। श्रीशुक उवाच इत्यादिष्टो भगवता महाभागवतो नृप। उद्धवः प्रणिपत्याह तत्त्वजिज्ञासुरच्युतम्। उद्धव उवाच योगेश योगविन्यास योगात्मन्योगसम्भव निःश्रेयसाय मे पूत स्यात्यागः-सन्न्यासलक्षणः। त्यागोऽयं दुष्करो भूमन् कामानां विषयात्मभिः सुतरां तयि सर्वात्मन् न भक्तैरीति मे मतिः। सोऽहं ममाहमिति मूढमतिर्विगाढस् त्वन्मायया विरचितात्मनि सानुबन्धे तत्त्वञ्जसा निगदितं भवता यथाहं संसाधयामि भगवन्नुसाधिवृत्यम्। सत्यस्य ते सदृश आत्मन आत्मनोऽन्यं वक्तारमीश विबुधेष्वपि नानुचक्षे। सर्वे विमोहितधियस्तव मायमे मे ब्रह्मादयस्तनुभृतो बहिरर्थभावः। तस्माद्भवन्तमनवद्यमनन्तपारं सर्वज्ञमीश्वरमकुण्ठविकुण्ठधीष्ण्यम्। निर्विण्णधीरहमुह द्विजिदानभित्तप्तो नारायणं नरसखं शरणं प्रपद्ये। श्रीभगवानुवाच प्रायेण मनुजा लोके लोकतक्तविचक्षणाः समुद्धरन्ति यमानमात्मनेवाशुभाषयात्। आत्मनो गुरुरात्मेव पुरुषस्य विशेषतः यत्प्रत्यक्षानुमानाभ्यां श्रेयो सावनुविन्दते। पुरुषत्वे च मां धीरः साङ्ख्ययोगविशारदाः आविस्तरां प्रपश्यन्ति सर्वशक्त्युपबृंहितम्। एकद्वित्रि चतुष्पादौ बहुपादस्तथा पदः बह्वयः सन्ति पुरः सृष्टास्तासां मे पौरुषि प्रिया। अत्र मां मार्गयन्तद्धा युक्ता हेतुभिरीश्वरम् गृह्यमाणैर्गुणैर्लिङ्गे ग्राह्यमनुमानतः। अत्राप्युदाहरन्तीमामितिहासं पुरातनम् अवधूतस्य संवादं यदोरामिति तेजसः। अवधूतं द्विजं कञ्चिन् चरन्तमकुतोभयं कविं निरीक्ष्य तरुणं यथोपप्रच्छ धर्मवेत्। यदुरुवाच कुतो बुद्धिरियं ब्रह्मन् न कर्तुः सुविशारद। यामासाद्य भवान् लोकं विद्वान् चरति बालवत्। प्रायो धर्मार्थकामेषु विवित्सायां च मानवः हेतुनैव समीहन्ते आयुषो यशस्वियः। त्वं तु कल्पः कविर्दक्ष सुभगो मृतभाषणः न कर्ता नेहसे कञ्चित् जण्ढो मत्तपिशाचवत्। जनेषु दह्यमानेषु कामलो भवदाग्निना न तप्यशग्निना मुक्तो गङ्गाभाङ्गास्तव इव द्विपः। त्वं हि न पृच्छतां ब्रह्मन् आत्मन्यानन्दकारणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः। श्रीभगवानुवाच यदुनैवं महाभागो ब्रह्मण्येन सुमेधसा पृष्ठः सुभाजितः प्राह प्रश्रयावनतं द्विज। ब्राह्मण उवाच सन्ति मे गुरवो राजन् बहवो बुद्धयुपाश्रिताः यत्तो बुद्धिमुपादाय मुक्तो टामीह ताच्छृणु। पृथिवी वायुराकाशम् आपोऽग्निश्चन्द्रमा रविः कपोतो जगरः सिन्धु पतङ्गो मधुकृद्गजः। मधुहा हरिणो मीना पिङ्गला कुरुरोर्भकः कुमारी कृतः सर्प ऊर्णनाभिः सुपेशकृत्। एते मे गुरवो राजश्चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिरेतेषान् मन्वशिक्षन्मिहात्मनः। यतो यदुन शिक्षामि यथा वानाहुसात्मज तत्तदा पुरुषव्याघ्र निबोध कथयामि ते। भूतेराक्रम्यमाणोऽपि धीरो देववशानुगेः तद्विद्वानचलैर्मार्गन् दन्वशिक्षं क्षितैर्भृतम्। सत्त्वत्रार्थ सर्वेह परार्थैकान्तसम्भवः साधु क्षिप्येत भूभृतो नागशिष्या परात्मतां। प्राणवित्येव सन्तुष्येन् मुनिर्नेवेन्द्रियप्रियेः ज्ञानं यथा न नश्येत नावकीर्येत वाङ्मनः। विश्वेष्वाभिसंयोगे नानाधर्मेषु सर्वतः गुणदोषप्यवेयात्मा न विसज्जेत वायुवत्। पार्थिवेषु देहेषु प्रविष्टस्य तद्गुणाश्रयः गुणे न युज्यते योगे गन्धर्वायुरवात्मतिक्। अन्तर्हितस्तस्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्याप्ता भवेच्छब्दमसङ्गात्मनो मुनिर्भनस्त्वं विदितस्य भावयेत्। तेजो बन्नमयर्भावैर्मेघाद्यैर्वायुनैरितेः न स्पृश्यते नभस्तद्वत् कालशिष्टैर्गुणैः पुमान्। स्वच्छ प्रकीर्तितः स्निग्धो माधुर्यस्तीर्थभुन्नृणां मुनिः पुनात्यपां मित्रिम् इक्षुपोस्पर्शकीर्तनेः। तेजस्वी तपसा दीप्तो दुर्धर्षो दरभाजनः
सर्वभक्षोऽपि युक्तात्मा नादत्ते मलमग्निवत् क्वचिन्नः क्वचित् स्पष्ट उपास्य श्रेय इच्छताम् भुक्ते सर्वत्र दातॄणां दहन् प्रागुत्तराशुभम् सोमायया शिष्टमिदं सदशलक्षणं विभो प्रविष्ट ईयते तत्त्वत् स्वरूपोऽग्निरिवेधसि विसर्गाद्यात् स्माशान्ता बहवा देहस्य नात्मनः कलानामिव चन्द्रस्य कालेनाव्यक्तवर्त्मना कालेन ह्यगवेगेन भूतानां प्रभवाप्ययो नित्यावपि न दृश्येते आत्मनोऽग्नेर्यथार्चिषाम् गुणैर्गुणानुपादत्ते यथा कालं विमुञ्चते न तेषु युज्यते योगी गोभिर्वा इव गोपतिः बुध्यते स्वेन भेदेन व्यक्तिस्थ इव तद्गतः लक्ष्यते स्थूलमतिभिरात्मा चावस्थितोर्कवत् नातिस्नेह प्रसंगो वा कर्तव्यः क्वापि केनचित् कुर्वन् विन्देत सन्तापं कपोत इव दीनधि कपोतः कश्चनारण्ये कृतनीडो वनस्पतो कपोत्या भार्यया सार्धम् उवास कतिचित् समाः कपोतो स्नेहगुणिता हृदयो गृहधर्मिणो दृष्टिं दृष्ट्याङ्गमङ्गेन बुद्धिं बुद्ध्या बबन्धतुः सय्यासनाटनस्थान वार्ता क्रीडाशनादिकम् मिथुनीभूय विस्तब्धो चेरतुर्वनराजिषु यं यं वाञ्छसि सारात् तर्पयन्त्यनुकम्पिता तं तं समनयत्कामं कृच्छेणाप्यजितेन्द्रियः कपोते प्रथमं गर्भं गृह्णीत काल आगते अण्डानि सुषवे नीडे स्वपत्युः सन्निधोसते तेषु काले व्यजायन्त रचिता वयवाहरे शक्तिभिर्दुर्विभाव्याभिः कोमलाङ्गतनुरुहा प्रजाः पुपुषतुः प्रीतो दम्पते पुत्रवत्सलो शृण्वन्तो कूजितं तासं निवृत्तो कलभाषितेः तासां पदत्ते सुस्पर्शे कूजितैर्मुग्धचेष्टितेः प्रत्युद्गमेरदीनानां पितरो मुदमापतुः स्नेहानुबद्धहृदया मन्योनं विष्णुमायया विमोहितो दीनधियो शिशूनः पुपुषतुः प्रजाः एकदा जग्मुतुस्तासाम् अन्नार्थं तौ कुटुम्बिनो परितः कानने तस्मिन् नर्तिनो चेरतुश्चिरं तिष्ठाता लुब्धकः कश्चित् यदिच्छातो वनेचरः जगृहे जालमातत्याचरतः स्वालयान्तिके कपोतश्च कपोती च प्रजापोषे सदोत्सुकौ गतो पोषणमादाय स्वनीडामुपजग्मतुः कपोते स्वात्मजान् वीक्ष्य बालकान् जालसन्वितान् तानभ्यधावत् क्रोशन्ते क्रोशतोभ्रीषदुःखिताः सा सकृत्स्नेहगुणिता दीनचित्ता जमायया स्वयं चाध्यस्तशिचा बद्धान् पश्यन्तपस्मृतः कपोतश्चात्मजान् बद्धात् आत्मनोऽप्यधिकान् प्रियान् भार्यां चात्मसमां दीनो विललातापदुःखितः अहो मे पश्यतापायम् अल्पपुण्यस्य दुर्मतेः अतृप्तस्य कृतार्थस्य गृहस्थे वर्गिको हतः अनुरूपानुकूला च यस्मै मे पतिदेवता शून्ये गृहे मां संत्यज्य पुत्रेश्वर्याति साधुभिः सोऽहं शून्ये गृहे दीनो मृतदारो मृतप्रजः जिजीविषे किमर्थं वा विधुरो दुःखजीवितः तास्तथैवात् वृताच्छिद्भिर्मृत्युग्रस्तान् विचेष्टतः स्वयं च कृपणः शिक्षु पश्यन्यप्यबुधोपतात् तं लब्ध्वा लुब्धकः क्रूरः कपोतं गृहमेधिनं कपोत्कान् कपोतिं च सिद्धार्थः प्रयोद्गृहम् एवं कुटुम्ब्य शान्तात्मा गन्धारामः पतत्रिवत् पुष्णन् कुटुम्बमं कृपणः सानुबन्धो वसीदते यः प्राप्यामानुसं लोकं मुक्तिद्वारमपावृतं गृहे सुखगवत्सक्तं तमारूढच्युतं विदुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे सप्तमोऽध्यायः अथाष्टमोऽध्यायः ब्राह्मण उवाच सुखमेन्द्रियकं राजन् स्वर्गे नरक एव च देहिनां यथा दुःखं तस्मान्नेच्छेत तद्बुधः ग्रासं सुमृष्टं विरशं महान्तं स्तोकमेव वा यदृच्छये वा पतितं ग्रसेदाजगरक्रियः शयिताहानि भूरिण निराहारोऽनुपक्रमः यदि नोपनमेद्यासो महाहीरिव्यदृष्टभुक् ओजसहो बलयुतं बिभ्रद्देहमकर्मकम् शयानो वेतनिद्रश्च नेहेतेन्द्रियवानपि मुनिः प्रसन्न गम्भीरो दुर्विगाह्यो दुरत्ययः अनन्तवारो यक्षोभ्य सीमितोद इवाणवः समृद्धकामो हीनो वा नारायणपरो मुनिः
नोत्सर्पेत न शुष्येत सरिद्भिरीव सागरः दिष्टा श्रियं देवमायं तद्भावे रजितेन्द्रियः प्रलोभितः पतत्यन्धे तमस्यग्रो पतङ्गवत् योषिद्धिरण्याभरणाम्बरादि लभ्येषु माया रचितेषु मूढ प्रलोभितात्मा युपभोगबुद्ध्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं स्तोकं ग्रसेत्याशं देहो वर्तेत यावता विहानासिंहनातिष्ठेत् वृत्तिं माधुकरीं मुनिः अणुभ्यश्च महद्भ्यश्च शास्त्रेभ्यः कुशलो नरः सर्वतः सारमादद्यात् पुष्पेभ्य इव षट्पदः शायन्तनं स्वस्तनं वा न सङ्गृह्णीत भिक्षितं पाणिपातोदरामत्तो मक्षिमेव न सङ्ग्रहे शायन्तनं स्वस्तनं वा न सङ्गृह्णीत भिक्षुकः मक्षिका एव सङ्गृह्णन् सह तेन विनश्यते पदापि युवतिं भिक्षुर्न स्पृशेत दारवीमपि स्पृशन् करीव बध्येत करिण्य अङ्गसङ्गतः नादिगच्छे स्त्रियं प्राज्ञः कर्हिश्चिन्न मृत्युमात्मनः बलाधिके सहन्येत गजैरन्यर्गजो यथा न देयं नापभोग्यं च लुब्धैर्यद्दुःखसञ्चितं भुङ्क्ते तदपिता चान्यो मधुहेवातविन्मधु सुदुःखोपार्जिते वित्ते शासनं गृहशाशिष मधुहेवाग्रतो भुङ्क्ते यतिर्वैगृहमेधिनां ग्राम्यगीतं न शृणुयात् यतिर्वनचरः क्वचेत् शिक्षेद्धरिणात् बद्धात् मृगयोगीतमोहितात् नित्यवादित्रगीतानि जुसन् ग्राम्याणि योषिताम् आशां क्रीडनको वस्य दृश्यसिंहो मृगीसुतः जिह्वयाति प्रमाथिन्या जनो रसविमोहितः मृत्युमिच्छद्य सद्बुद्धिर्मीनस्तु बडिशर्यथा इन्द्रियाणि जयन्त्यासु निराहारा मनीषिणः वर्जयित्वा तु रसनं तन्निरन्नस्य वर्धते यावज्जितेन्द्रियो न स्यात् विजितान्येन्द्रियः पुमान् न जयेद्रसनं यावत् जितं सर्वं जिते रसे पिङ्गलानाम वैश्यासीत् विदेहा नगरे पुरा तस्यामे शिक्षितं किञ्चित् निबोध निपनन्दन सा स्वैरिण्ये कदा कान्तं सङ्केत उपनेष्यते अभूत्काले बहिर्द्वारि बिभ्रते रूपमुत्तमं मार्ग आगच्छतो वीक्ष्य पुरुषान् पुरुषर्षभ सा शुल्कदान् वित्तवतः कातान्मेनर्थकामुका आगतेष्वापयातेषु सा सङ्केतोपजीवने अप्यन्यो वित्तवान् कोऽपि मामुपैष्यति भूरिदः एवं दुराशयाधस्त निद्राद्वारे अवलम्बते निर्गच्छन्ति प्रविशते निशीतं समपद्यत तस्या वित्ताशया शुष्यत् वक्त्राया दीनचेतसः निर्वेदः परमो जज्ञे चिन्ता हेतुः सुखावः तस्या निर्विण्णचित्ताय गीतं शृणु यथा मम निर्वेदम् आशपाशानां पुरुषस्य यथा शशिः न ह्यङ्गा जाति निर्वेदो देहबन्धं जिहासते यथा विज्ञानरहितो मनुजो ममतां नृप पिङ्गलौ उवाच अहो मे मोहविततिं पश्यता विजितात्मनः या कान्ता दशतः कामं कामयेयेन बालिशा सन्तं समीपे रमणं रतिप्रदं वित्तप्रदं नित्यमिमं विहाय अकामदं दुःखभयादिशोकम् ओहप्रदं तुच्छमहं भजेज्ञा अहो मयात्मा परितापितो वृथा साङ्केतवृत्त्यात् विगृह्य वार्तया त्रैणानराद्यार्थत्रिशोऽनुशोच्यात् कृतेन वित्तं रतिमात्मनेच्छति यदस्तिभिर्निर्मितवंशवंशस्थूणं त्वचारो मनखेऽपि नद्धं क्षरन्नवद्वारमगारमेतत् विणमूत्रपूर्णं मधुपेतिकान्या विदेहानां पुरे ह्यस्मिन् न हेमेकेव मूढभिः यानमिच्छन्त सत्यस्मात् आत्मदात् काममुच्यतात् सूहृत्श्रेष्ठतमो नाथ आत्मा चायं शरीरिणां तं विक्रीयामनेवाहं रमेनेन यथा रमा कियत्प्रियं ते व्यभजन् कामा ये कामदा नरः आद्यत्तवन्तो भार्याया देवा वा कालविद्रुताः नूनं मे भगवान् प्रेतो विष्णुः केनापि कर्मणा निर्वेदोऽयं दुराशाया यन्मे जातः सुखावः मैवं शुर्मन्दभाग्यायः क्लेशा निर्वेदहेतवः येनानुबन्धं निर्हृत्य पुरुषः सममिच्छते तेनोपकृतमादाय शिरसा ग्राम्यसङ्गता त्यक्ता दुराशाः शरणं व्रजामि तमधीश्वरं सन्तुष्टा सद्दधत्येद यथा लाभेन जीवते
विहराम्यामनुवेहाम् आत्मनारमणेन वै संसारकूपे पतितं विषयैर्मुषिते क्षणम् ग्रस्तं कालाहिनात्मानं कोऽन्यस्त्रातुमधीश्वरः आत्मैव ह्यत्मनो गोप्ता निर्विद्येत यदाखिलात् अप्रमत्त इदं पश्येत् ग्रस्तं कालाहिना जगत् ब्राह्मण उवाच एवं व्यवसितमतिर्दुराशं कान्ततर्षजां चित्तोपशाममास्थाय शय्यामुपवेश सा आशा हि परमं दुःखं नैराश्यं परमं सुखं यथा संचित्य कान्ताशं सुखं सुस्वापपिङ्गला इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् 11 स्कन्धे 8मोऽध्यायः। अथ 9मोऽध्यायः। ब्राह्मण उवाच परिग्रहो हि दुःखाय यद्यत् प्रियतमं नृणाम् अनन्तं सुखमाप्नोति तद्विद्वान् यस्तु किञ्चनः सामिषं कुरुरं जघ्नुर्बलिनो ये निरामिषाः तदामिषं परित्यज्य स सुखं समविन्दत न मे मानवमानोऽस्तु न चिन्ता गेहपुत्रिणाम् आत्मक्रीड आत्मरतिर्विचरामीह बालवत् द्वावेव चिन्तया भुक्तो परमानन्द आप्लुतो यो विमुक्तो जडो बालो यो गुणेभ्यः परं गतः क्वचित् कुमारे त्वात्मानं मृणानान्यमागतान् स्वयं तानर्हयामास क्वापि यातेषु बन्धुषु तेषामभ्यवराहार्थं शाली न रहसि पार्थिव अवन्धन्त्या प्रकोष्ठस्य चक्रो शङ्खासनं महत् सा तज्जुगुप्सितं मत्वा महती व्रीडिता ततः बभञ्जे केकशः शङ्खान् दो पाण्योरशेषयत् उभयोरप्यबुद्घोषो ह्यवधन्त्यात्मसङ्ख्ययोः तत्रापेकं निर्भिदेत् अकस्मान्नाभवध्वनिः अन्वशिक्षमिमं तस्य उपदेशमरिन्दम लोकाननुचरेन्नेतान् लोकतत्त्वविवित्सया वासे बहुनां कलहो भवेद्वार्तावयोरपि एक एव चरे तस्मात् कुमार्या इव कङ्कणः मन एकत्र संयुज्य जितश्वासो जिताशनः वैराग्याभ्यासयोगेन ह्रियमाणमतन्द्रितः यस्मिन् मनोलब्धपदं यदेतत् शनैः शनैर्मुञ्चति कर्मरेणून् सत्त्वेन वृद्धेन्द्रजस्तमश्च विधूय निर्वाणमुपेत्य निन्धनम् तदेवमात्मन्यवरुद्धचित्तो न वेद किञ्चित् बहिरन्तरं वा यथेषुकारो नृपतिं रजन्तम् ईशो गतात्मा न ददर्श पार्श्वे एकचार्यनिकेतस्यात् प्रमत्तो गुहाशयः अलक्ष्यमाण आचार्यर्मुनिरेकोल्पभाषणः गृहारम्भोति दुःखाय विफलश्च ध्रुवात्मनः सर्पपरकृतं वेश्य प्राविश्य सुखमेधत एको नारायणो देवः पूर्वशिष्टं समायया संहृत्य कालकलया कल्पान्त इदमीश्वरः एक एवाद्वितीयो भूत् आत्मधारोऽखिलाश्रयः कालेनात्मानुभावेन साम्यं नीतासु शक्तिषु सत्त्वादिष्वादिपुरुषः प्रधानपुरुषेश्वरः परावराणां परमा आस्ते कैवल्यसङ्गितः केवलानुभवानन्द सन्दोहो निरुपाधिकः केवलात्मानुभावेन स्वमायं त्रिगुणात्मिकां संक्षोभयन् सृजत्यादो तया सूत्रमरिन्दम तामाहुस्त्रीगुणव्यक्तिं सृजन्ते विश्वतोमुखं यस्मिन् प्रोतमिदं विश्वं येन संसरते पुमान् यथो नानाभिधयाद्दूणां सन्तत्य वक्त्रतः तया विहित्य भूयस्तां ग्रसत्येवं महेश्वरः यत्र यत्र मनोदेहि धारयेत् सकलं धिया स्नेहद्वेषाद्भयत्वापि याति तत्स्वरूपतां कीटापेशस्कृतं ध्यायन् कूड्यान्तेन प्रवेशितः याति तत्सात्मदां राजन् पूर्वरूपमसञ्जतन् एवं गुरुभ्य एतेभ्य एषा मे शिक्षिता मतिः स्वात्मोपशिक्षितां बुद्धिं शृणु मे वदतः प्रभो देहो गुरुमं विरक्ति विवेक हेतुर्विभ्रस्म सत्त्वनिधनं सततार्त्युदर्कम् तत्त्वान्यनेन विमशामि यथा तथापि पारक्यमित्यवशितो विचराङ्गसङ्ग जायात्मजार्थपशुभृत्य गृहाप्तवर्गान् पुष्णाति यत्प्रियचिकेषु तया वितन्वन् स्वान्ते सकृच्छमवरुद्धनः सदेह शिष्टास्य बीजमवसीदति वृक्षधर्मा जिह्वैकतो मुमकर्षति कर्हितर्ष शिष्णोन्यतस्तव गुदरं श्रवणं कुतश्चित्
घ्राणोऽन्यतश्च फलदृक्वच कर्मशक्तिर्भव्यसपज्ञ इव गेहपतिं लुनन्ते सृष्ट्वा पुराणि विविधान्यजयात्मशक्त्या वृक्षान् सरेस्पृश पशून् खगदंश मत्स्यान् तैस्तैरतुष्टहृदया पुरुषं विधाय ब्रह्मावलोकधिषणं मुदमापतेयः लब्ध्वा सुदुर्लभमिदं बहु सम्भवान्ते मानुष्यमर्थदमनित्यमपीह धीरः तूर्णं यतेतनपते धनुमुद्य यावन् निःशेषसाय विषयः खलु सर्वतः स्यात् एवं संजात वैराग्य विज्ञानालोक आत्मने विचरामि महिमेतां मुक्तसङ्गो न हंकृते न हे कस्मात् गुरुर्ज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्मेतद्द्वितीयं वै गीयते बहुधर्षिभिः श्रीभगवानुवाच इत्युक्ता सा यदुं विप्रस्तमामन्त्य गभीरधे वन्दितोऽभ्यर्थितो राज्ञा ययो प्रीतो यथागतम् अवधूतवचः श्रुत्वा पूर्वेषां नः स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तो बभूवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 9मोऽध्यायः। अथ 10मोऽध्यायः। श्रीभगवानुवाच मयोदिते स्ववहितः स्वधर्मेषु मदाश्रयः वर्णासमकुलाचारम् एकामात्मा समाचरेत् अन्वीक्षेषु विशुद्धात्मा देहिनां विषयात्मनां गुणेषु तत्त्वध्यानेन सर्वारम्भ विपर्ययम् सुप्तस्य विषयालोका ध्यायतो वा मनोरथः नानात्मकत्वाद् विफलस्तथा भेदात्मधिर्गुणैः निवृत्तं कर्म सेवेता प्रवृत्तं मत्पदत्यजेत् जिज्ञासायां सम्प्रवृत्तो नाद्रियेत् कर्म चोदनां यमानभीक्षणं सेवयेत् नियमानं मत्परः क्वचेत् मदभिज्ञं गुरुं शान्तम् उपासीत मदात्मकम् अमान्यमत्सरो दक्षो निर्ममो दृढसोद्धृतः आसक्तरोऽर्थजिज्ञासुर्न सूयूरमोघवाक् जायापत्यगृहक्षेत्र स्वजनद्रविणादिषु उदासीनः समं पश्यन् सर्वे स्वर्थमिवात्मनः विलक्षणः स्थूलसूक्ष्मात् देहात् दात्मेक्षितात् स्वदेक् यथाग्निदारुणो दाह्यात् दाहकोऽन्यः प्रकाशकः निरोधोपत्यप्रीह्यन्नात् नात्वं तत्कृतान् गुणान् अन्तः प्रविष्टः आधत्त एवं देहि गुणान्तरः योषो गुणैर्विरचितो देहोऽयं पुरुषस्य हि संसारस्तन्निबन्धोऽयं पुंसो विद्याचिदात्मनः तस्माज्जिज्ञासयात्मानमात्मस्थं केवलं परं संगम्य निरसेदेतत् वस्तुबुद्धिं यथाक्रमम् आचार्योरणिराध्यः स्यात् दन्ते वाशुत्तरारणिः तत्सन्धानं प्रवचनं विद्यासन्धि सुखावः वैशारदी साति विशुद्धबुद्धिर्धुनोति मायं गुणसम्प्रसूताम् गुणाश्च सन्धय्य यदात्तमेतत् स्वयं च सामर्थ्य समिदत् यथाग्निः अथैषां कर्मकर्तॄणां भोक्तॄणां सुखदुःखयोः नानात्वमथ नित्यवं लोककालागमात्मनां मन्यसे सर्वभावानां संस्थायोपत्तिकी यथा तत्तदाकृतिभेदेन जायते विद्यते च धीः एवमप्यङ्ग सर्वेषां देहिनां देहयो गतः कालावयवतः सन्ते भावा जन्मादयो सकेत् अत्रापि कर्मणां कर्तुर्स्वातन्त्र्यं च लक्ष्यते भोक्तुश्च दुःखसुखयोः कोऽन्वर्थो विवशं भजेत् न देहिनां सुखं किञ्चित् विद्यते विदुषामपि तथा च दुःखं मूढानां वृथाहङ्करणं परं यदि प्राप्तिं विघातं च जानन्ति सुखदुःखयोः तेऽप्यद्धाना विदुर्योगं मृत्युर्न प्रभवेद्यथा कोऽनर्थः सुखयत्येनं कामो वा मृत्युरन्तिके आघातं नीयमानस्य बद्धस्येव न तुष्टिदः श्रुतं च दृष्टवद्दुष्टं स्पर्धासूयात्यव्ययेः बह्वन्तराय कामात्वात् कृषिवच्चापि निष्फलम् अन्तराये रविहितो यदि धर्मः स्वनुष्ठितः तेनापि निर्जितं स्थानं यथा गच्छति तच्छृणु इष्ट्वेह देवदायज्ञः स्वर्लोकं याति याज्ञिकः भुञ्जीतादेववत्तत्र भोगान् दिव्यान् निजार्जितान् स्वपुण्योपचिते शुभ्रे विमान उपगीयते गन्धर्वे विहरन् मध्ये देवीनां यज्ञवेशधृक्
स्त्रीभिः कामगयानेन किङ्कणीजालमालिना क्रीडन्न वेदात्मपातं सुरकीडेषु निर्भितः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्यः पतत्यर्वाक् निच्छन् कालाचालितः यद्य धर्मरतः संगात् दशतां विजितेन्द्रियः कामात्मा कृपणो लुब्धः श्रेणो भूतविहिंसकः पशूना विधिना लभ्य प्रेतभूतगणान् यजन् नरकान् वशो जन्तर्गत्वा यातुल्बलं तमः कर्माणि दुःखोद्धरकाणि कुर्वन् देहेन तै पुनः देहमाभजते तत्र किं सुखं मत्यधर्मिणः लोकानां लोकपालानां मद्भयं कल्पजीविनां ब्रह्मणोऽपि भयं मत्तो विपरार्धपरायुषः गुणाः सृजन्ति कर्माणि गुणो न सृज्यते गुणान् जीवस्तु गुणसंयुक्तो भुङ्क्ते कर्मफलान्यसो यावच्चाद्गुणवैषम्यं तावन्नानावत्मनः नानावत्मात्मनो यावत् पारतन्त्यं तदेव हि यावदच्चास्वतन्त्रं त्वं तावदीश्वरतभयं य एतत् समुपासीनन् तस्ते मुह्यन्ति सुचर्पिताः काल आत्मगमो लोकः स्वभावो धर्म एव च इति मां बहुवा प्राहुर्गुणव्यतिकरेष्वते उद्धव उवाच गुणेषु वर्तमानोऽपि देहजेष्वानपावृतः गुणे न बध्यते देहि बध्यते वा कथं विभो कथं वर्तेत विहरेत्यैर्वा ज्ञायेत लक्षणैः किं भुञ्जीतोत विसृच्छे शयिताशीतयाति वा एतदच्युतमे ब्रूहि प्रश्नं प्रश्नविदाम्बर नित्यमुक्तो नित्यबद्ध एक एवेति मे भ्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यामसंहितायाम् एकादशस्कन्धे भगवद्युद्धसंवादे दशमोऽध्यायः। अथैकादशोऽध्यायः। श्रीभगवानुवाच बद्धो मुक्त इति व्याख्या गुणतो मे न वस्तुतः गुणस्य माया मूलत्वान्न मे मोक्षो न बन्धनं शोकमोहो सुखं दुःखं देहापतिश्च मायया स्वप्नो यथात्मनः ख्याते संश्रीतिर्न तु वास्तवे विद्या विद्ये ममत्तनो विद्ययुद्धव शरीरिणां मोक्षबन्धकरी आद्ये मायया मे विनिर्मिते एकस्यैव ममांसस्य जीवस्यैव महामते बन्धोस्य विद्ययानादिर्विद्यया च तथेतरः अथ बुद्धस्य मुक्तस्य वैलक्षण्यं वदामि ते निरुद्धधर्मिणोस्तात् स्थितयोरेकधर्मणि सुपर्णावेतो सदृशो सखायो यदृच्छयेतो कृतनीडो च वृक्षे एकस्तयो खादति पिप्लनाम मन्यो निरन्नोऽपि बलेन भूयान् आत्मानमन्यं च स वेद विद्वान् पिप्पलादो न तु पिप्पलादः यो विद्यया युक्तः स तु नित्यबद्धो विद्यामयो यः स तु नित्यमुक्तः देहस्थोऽपि देहस्थ विद्वान् स्वप्नाद्यतोत्थितः अदेहस्थोऽपि देहस्थ कुमतिः स्वप्नदृग्यथा इन्द्रियेन्द्रियार्थेषु गुणैरपि गुणेषु च गृह्यमाणेष्वहं कुर्यान् विद्वान् यत्त्वविक्रयः दैवाधीने शरीरस्मिन् गुणभाव्येन कर्मणा वर्तमानो बुधस्तत्र कर्तास्मीति निबध्यते एवं विरक्तः शयन आसनाट नमज्जने दर्शनस्पर्शनघ्राण भोजनश्रवणादिषु न यथा बध्यते विद्वान् तत्र तत्रादयन् गुणान् प्रकृतिस्थोऽप्यसंसक्तो यथा खं सवितानिलः वैशारद्येक्षया सङ्गश्रितया छिन्न संशयः प्रतिबुद्ध इव स्वप्नान् नात्वाद्विनिवर्तते यस्य सुवीर्ति संकल्प प्राणेन्द्रियमनोधियां वृत्तयः स विनिर्मुक्तो देहस्थोपेहि तद्गुणैः यस्यात्मा हिंसेत हिंसेर्येन येन किञ्चित् यदिच्छया अर्च्यते वा क्वचित् तत्र न व्यतिक्रियते बुधः न स्तुवीत न निन्देत कर्वतः सात्वसाधु वा वदतो गुणदोषाभ्यां वर्जितः समतिं मुनिः न कुर्यान् वदेत्किञ्चन न ध्यायेत् सात्वसाधु वा आत्मा रामो नयावृत्या विचरेज्जड्डमन्मुनिः शब्दब्रह्माणि निष्णातो न निष्णायात् परे यदे समस्तस्य शमफलो ह्येधेनूमिव रक्षतः गां दुग्धदोहामसतिं च भार्यां देहं पराधीनमसत्प्रजां च वित्वं त्वतीर्थीकृतमङ्गवाचां हीनां मया रक्षति दुःखदुःखी यस्यां न मे पावनमङ्गकर्म
स्थित्युद्भव प्राणनिरोधमस्य लीलावतारे सितजन्मवा स्यात् वन्ध्यां गिरं तां बिभ्रियान्न धीरः एवं जिज्ञासयापोह्य नानात्वभ्रममात्मने उपारमेत विरजं मनोमर्यर्प्य सर्वगे प्रेक्ष्य समाचर श्रद्धालुर्मे कथा शृण्वन् सुभद्रालोकपावनिः गायन्नुस्मरन् कर्म जन्म चाभिनयन् मुहुः मदर्थे धर्मकामार्थ नाचरन् मदपाश्रयः लभते निश्चलां भक्तिं मयुद्धौ सनातने सत्संग लब्ध्वा भक्त्या मयि मांसा उपासिता स वै मे दर्शितं सद्भिर्रञ्जसा विन्दते पदम् उद्धव उवाच साधुस्तवोत्तमश्लोका मत कीदृग्विधः प्रभो भक्तिस्त्वयुपयुज्येत कीदृशी सद्भिरादृता एतन्मे पुरुषाध्यक्ष लोकाध्यक्ष जगत्प्रभो प्रणतायानुरुक्ताय प्रपन्नाय च कथ्यताम् त्वं ब्रह्म परमं व्योम पुरुषः प्रकृते परः अवतीर्णोऽसि भगवन् स्वेच्छोपात्तपृथक् बभू श्रीभगवानुवाच कृपालुरकृतद्रोह स्थितिक्षु सर्वदेहिनां सत्यसारो नवद्यात्मा समः सर्वोपकारकः कामे रहत धीर्दान्तो मुदो सूचिरकिञ्चनः अनीहो मिद्भुक्षान्तः स्थिरो मच्छरणो मुनिः अप्रमत्तो गभीरात्मा धृतिमाञ्जीत षड्गुणः अमानीमानदः कल्पो मैत्रः कारुणिकः कविः आज्ञा एवं गुणान् दोषन् मयाधिष्ठानपि स्वकान् धर्मान् सन्त्यज्य यः सर्वान् मां भजे स सत्तमः ज्ञात्वा ज्ञात्वा त्वयैवे मां यावन्याश्चास्मि यादृशः भजन्त्यन्यन्यभावेन ते मे भक्ततमा मताः मलिङ्गमदभक्तजन दर्शनस्पर्शनार्चनं परिचर्यास्तुतिप्रभ गुणकर्मानुकीर्तनं मत्कथाश्रवणे श्रद्धा मदनुध्यानमुद्धव सर्वलाभोपहरणं दासेनात्मनिवेदनं मज्जन्म कर्म कथनं मम पर्वानुमोदनं गीतताण्डववादित्र गोष्ठिभिर्मद्गुहोत्सवः यात्रा बलिविधानं च सर्ववार्षिकपर्वसु वैदिके तान्त्रिके दीक्षा मदीयव्रतधारणं ममार्चास्थापने श्रद्धा स्वतः संहत्य चोद्यमः उद्यानोपवना क्रीडा पुरमन्दिरकर्मणे सम्मार्जनोपलेपाभ्यां सेवकमण्डलवर्तने गृहशुश्रूषणं मह्यं दासवत्प्यदमायया अमानित्वमदिद्भित्वं कृतस्यापरिकीर्तनम् अपि दीपावलोकं मे नोपयुज्यान्निवेदितं यद्यदिष्टतमं लोके यच्चाति प्रियमात्मनः ततन्निवेदयेन्मह्यं तदानन्त्याय कल्पते सूर्योऽग्नि ब्राह्मणो गावो वैष्णव्यः गममरुज्जलम् भूरात्मा सर्वभूतानि भद्रपूजापदानि मे सूर्ये तु विद्ययात्रय्या हविषाग्नो यजेतमाम् आतिथ्येन तु विप्राग्रे गोस्वङ्गं यवसादिना वैष्णव्ये बन्धुसकृतया हृदि खेध्याननिष्ठया वायो मुख्यधियातो ये द्रव्ये स्तोय पुरस्कृते स्थण्डिले मन्त्रहृदयैर्भोगैरात्मानमात्मने क्षेत्रज्ञं सर्वभूतेषु समत्वेन यजेत्तमाम् धिष्णेष्वेति मद्रूपं शङ्खचक्रगदाम्बुजे युक्तं चतुर्भुजं शान्तं ध्यानान्मर्चेत् समाहितः इष्टापूर्तेन मामेवं यो यजेत् समाहितः लभते मयि सद्भक्तिं मत्स्मृतिः साधु सेवया प्रायेण भक्तियोगेन सत्सङ्गेन विनोद्धव नोपायो विद्यते सद्भ्यं प्रायणं हि सतामहम् अथे तत्परमं गुह्यं शृण्वतो यदुनन्दन सगोप्यमपि वक्ष्यामि त्वं मे भृत्यः सुहृत्सखा इति श्रीमद्भागवते महापुराणे पारमहंस्यामसंहितायाम् 11 स्कन्धे 11 अथ 12 श्रीभगवानुवाच न रोधयति मां योगो न साक्ष्यं धर्म एव च न स्वाध्यायस्तपस्यागो नेष्टापूर्तं न दक्षिणा व्रतानि यज्ञछन्दांसि तीर्थानि नियमायमाः यथा वरुन्धे सत्सङ्गं सर्वसङ्गापहो हि माम् सत्सङ्गेन हि दैताये व्यासुधाना मृगाः खगाः गन्धर्वाप्सरसो नागः सिद्धाचारणगुह्यकाः
विद्याधरा मनुष्येषु वैश्यः शूद्रः स्त्रियोऽन्त्यजाः रजस्तमः प्रकृतिस्तस्मिन् तस्मिन् युगे नघ बहवो मत्पदं प्राप्तस्त्वाष्ट्राकायाथवादयः वृषपर्वा बलिर्बाणो मयश्चाथ विभीषणः सुग्रीवो हनुमानिक्षो गजो गृध्रो वृणिक्पतः व्याधः कुब्जा व्रजे गोप्यो यज्ञपत्न्यस्तथा परे तेनाधीतश्रुतिगणा नोपासीत महत्तमाः अव्रता तप्ततपसः सत्सङ्गामामुपागतः केवलेन हि भावेन गोप्यो गावो नगा मृगाः येने मूढधियो नागाः सिद्धा मामीयुरञ्जसा यं न योगेन साङ्ख्येन दानवृत्तपोध्वरेः व्याख्या स्वाध्याय सन्न्यासे प्राप्नुयाद्यत्नवानपि रामेण सार्धं मथुरां प्रणीते स्वाफल्किना मय्यनुरक्तचित्ताः निगाढभावेन न मे वियोग तीव्राधयोन्यं ददृशो सुखाय तास्तः क्षपा प्रेष्ठतमेन नीता मय्येव वृन्दावनगोचरेण क्षणार्थवत्तः पुनरङ्गतासां हीना मया कल्पसमा बभूव तानाविदन्मय्यनुसङ्गबद्ध धिया स्वमात्मानमदस्ततेऽथम् यथा समाधो मुनयोब्धितो ये नद्यः प्रविष्टा इव नामरूपे मत्कामारमणं जारं स्वरूपोऽपितो बलाः ब्रह्म मां परमं प्रापो सङ्गाच्छत् सहस्रशः तस्मात् मुग्धवोत्सृज्य चोदनां प्रतिचोदनां प्रवृत्तं च निवृत्तं च श्रोतव्यं श्रुतमेव च मामेकमेव शरणम् आत्मानं सर्वदेहिनां याहि सर्वात्मभावेन मया चाह्यः कुतो भयः उद्धव उवाच संशयः शृण्वतो वाचं तव योगेश्वरेश्वर न निवर्तत आमस्थो येन भ्राम्यति मे मनः श्रीभगवानुवाच स एष जीवो विवरप्रसूतिः प्राणेन घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्ममुपेत्य रूपं मात्रा स्वरो वर्ण इति स्थविष्टः यथा नखे नीलबन्धुरुष्मा बलेन दारुण्यधिमथ्यमानः अणुप्रजातो हविषा समिध्यते तथैव मे व्यक्तिरियं हि वाणी एवं गतिः कर्म गतिर्विसर्गो घाणो रसो दृक्स्पर्शः श्रुतिश्च संकल्प विज्ञानमथाभिमानः सूत्रं रजः सत्त्वतमो विकारः अयं हि जीवस्त्रिवितब्जयो निरक् व्यक्त एको वयसा स आद्यः विश्लिष्ट शक्तिर्बहुधेव भाति बीजानि योनिं प्रतिपद्य यद्वत् यस्मिन्निदं प्रोतमशेषमोतं पटो यथा तन्तुवितान संस्था य एष संसारतरुः पुराणः कर्मात्मकः पुष्पफले प्रसूते द्वे अस्य बीजे शतमूलस्त्रिनालः पञ्चस्कन्धः पञ्चरस प्रसूतिः दशैकशाखो द्विसुपर्णनीडस्त्रिवल्कलो द्विफलोर्कप्रविष्टः अदन्ति चैकं फलमस्य गृध्रा ग्रामे चरा एकमरण्यवासाः हंसाय एकं बहुरूप्यमिज्यर्मायामयं वेद स वेदवेदम् एवं गुरूपासन एकभक्त्या विद्याकुठारेण वशितेन धीरः विवृश्च जीवात्सयमप्रमत्तः सम्पद्य चात्मानमथ त्यजास्त्रम् इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् 11 स्कन्धे 12 अथ 13 श्रीभगवानुवाच सत्त्वं रजस्तम इति गुणा बुद्धेरन चात्मनः सत्त्वेनान्यतमो हन्यात् सत्त्वं सत्त्वेन चैव हि सत्त्वात् धर्मो भवेद्वृद्धात् पुंसो मद्भक्तिलक्षणः सात्विकोपासया सत्त्वं ततो धर्मः प्रवर्तते धर्मो रजस्तमो हन्यात् सत्त्ववृद्धिरनुत्तमः आशु नश्यति तन्मूलो ह्य धर्म उभये हते आगमोपः प्रजाप्रेषः कालः कर्म च जन्म च ध्यानं मन्त्रोऽथ संस्कारो दशैते गुणहेतवे तत्तत्सात्विकमैवैषां यद्यद्वृद्धा प्रचक्षते निन्दन्ते तामसं तत्तत् राजसं तदुपेक्षितम्
सात्विकान्येव सेवेत पुमानः सत्त्वविवृद्धये ततो धर्मस्ततो ज्ञानं यावत् स्मृतिरपोहनम् वेणुसङ्घर्षजो वह्निर्दग्ध्वा साम्याति तद्वनम् एवं गुणव्यत्ययजो देह शाम्यति तत्क्रियः उद्धव उवाच विदन्ते मर्त्यः प्रायेण विषयान् पदमापदां तथापि भुञ्जते कृष्ण तत्कथं स्वखराजवत् श्रीभगवानुवाच अहमित्यन्थ यथा बुद्धि प्रमत्तस्य यथा हृदि उत्सर्पते रजो घोरं ततो वैकारिकं मनः रजो युक्तस्य मनसः संकल्पः सविकल्पकः ततः कामो गुणध्यानात् दुस्सहस्यान्निधि दुर्मतेः करोति कामवसगः कर्माण्यविजितेन्द्रियः दुःखोदर्काणि सम्पश्यन् रजो वेगविमोहितः रजस्तमोभ्यां यदपि विद्वान् विक्षिप्तबुद्धिः पुनः आतन्द्रितो मनो युज्यन् दोषदृष्टिर्न सज्जते अप्रमत्तो नुयुञ्जीथ मनो मय्यर्पयच्छनेः अनिवृण्णो यथा कालं जितश्वासो जितासनः एतावान्योग आदिष्ट माच्छिष्ये सनकादिभिः सर्वतो मन आकृष्य मय्यद्भावयिष्यते यथा उद्धव उवाच यदा त्वं सनकादिभ्यो येन रूपेण केशव योगमादिष्टवानेतत् रूपमिच्छामि वेदितुम् श्रीभगवानुवाच पुत्रा हिरण्यगर्भस्य मानसा सनकादयः पाप्रच्छो पितरं सूक्ष्मं योगस्यैकान्त किं गते सनकादय ऊचुः गुणे स्वाविशते चेतो गुणाश्चेतसि च प्रभो कथमन्योन्य सन्त्यागो मुमुक्षोरतितीर्तिशोः श्रीभगवानुवाच एवं पृष्ट महादेवः स्वयं भूर्भूतभावनः ध्यायमानः प्रश्नबीजं नाभ्यपद्यत कर्मधिः स मामचिन्तयद्देवः प्रश्नपारत्तितीर्षया तस्याहं हंसरूपेण सकाशमगमं तदा दृष्ट्वा मां त उपप्रज्ञा कृत्वा पादाभिवन्दनम् ब्रह्माणमग्रतः कृत्वा पाप्रच्छो को भवानिति इत्यहं मुनिभिः पृष्टस्तत्त्वजिज्ञासुभिस्तदा यदवोचमहं तेभ्यस्तदुद्धवा निबोध मे वस्तुनो यद्यनानावत् आत्मानः प्रश्न ईदृशः कथं घटेत वो विप्रा वक्तर्वा मे क आश्रयः पञ्चात्मकेषु भूतेषु समानेषु च वस्तुतः को भवानीति वः प्रश्न वाचारम्भो ह्यनर्थकः मनसा वचसा दृष्ट्या गृह्यतेऽन्येपदिन्द्रियैः अहमेव न मतोऽन्याद् इति बध्यन्न मञ्जसा गुणेष्वाविशते चेतो गुणाश्चेतसि च प्रजाः जीवस्य देह उभयं गुणाश्चेतो मदात्मनः गुणेषु चाविसच्चित्त मोभिघ्नं गुणसेवया गुणाश्च चित्तप्रभवा मद्रूप उभयं त्यजेत् जाग्रतस्वप्नः सुसुप्तं च गुणतो बुद्धिवृत्तयः तासां विलक्षणो जीवा साक्षित्वेन विनिश्चितः यर्हि संसृतिबन्धो य आत्मनो गुणवृत्तिदः मैथुर्ये स्थितो जह्यात् त्यागस्तद्गुणचेतसाम् अहङ्कारकृतं बन्धम् आत्मनोऽर्थ विपर्ययम् विद्वान् निर्विद्य संसार चिन्ता तौर्ये स्थितः त्यजेत् यावन्नानार्थदीपुंसो न निवर्तेत युक्तिभिः जागत्यापि स्वप्नज्ञः स्वप्ने जागरणं यथा असत्त्वादात्मनोन्येषां भावानां तत्यताभिधा गतयो हेतवश्चास्य मृषा स्वप्नदृशो यथा यो जागरे बहिरनुक्षणधर्मिणोऽर्थान् भुङ्क्ते समस्तकरणे धिति तद्ददीक्षान् स्वप्ने सुसुप्त उपसंहरत स एकः स्मृत्यन्वयात्रिगुणवृत्तिदृगेन्द्रियेशः एवं विमिश्य गुणतो मनसस्यवस्था मन्मायया मयि कृता इति निश्चितार्थाः संच्छिद्य हार्दमनुमानसदुत्तितीक्ष्ण जानाति न भजतमाखिल संशयाधिम् ईक्षेत विभ्रमिदमनसो विलासं दुष्टं विनष्टमतिलोलमलाचचक्रम् विज्ञानमेकमरुधेव विभाति माया स्वप्नस्निधा गुणविसर्गकृतो विकल्पः दृष्टिं ततः प्रतिनिवर्त्य निवृत्य तीक्ष्णः तूष्णीं भवे निजसुखानुभवो निरीह स
सन्दृश्यते क्वच यदीदमवस्तु बुद्ध्या त्यक्तं भ्रमाय न भवेत् स्मृतिरानिपातात् देहं च नश्वरमवस्थितमुत्थितं वा सिद्धो न पश्यति यतोऽध्यमगत्स्वरूपं देवादपेतमुत देववसादुपेतं वासो यथा परिकृतं मदिरामदान्धः देहोऽपि देववशगः खलु कर्म यावत् स्वारम्भकं प्रतिसमीक्षत एव सासुः तं सप्रपञ्चमधिरूढसमाधियोगः स्वाप्नं पुनर्न भजते प्रतिबुद्धवस्तुः मयेतदुक्तं वो विप्रा गुह्यं यत् साङ्ख्ययोगयोः जानीतामागतं यज्ञं युष्मद्धर्मविवक्षया अहं योगस्य साङ्ख्यस्य सत्यर्थस्य तेजसः परायणं द्विजश्रेष्ठा श्रियः कीर्तेर्दमस्य च मा भजन्ति गुणः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मानं साम्यसङ्गादयो गुणाः इति मे छिन्न सन्देहा मुनियः सनकादयः सभाजयित्वा परया भक्त्या गृणत संस्तवेः तेरहं पूजितः सम्यक् संस्तुतः परमर्षभिः प्रत्ययाय सुखं धाम पश्यतः परमेष्ठिनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 13 अथ 14 उद्धव उवाच वदन्ते कृष्णश्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यम् उताहो एकमुख्यता भवतोदाहृतः स्वामिन् भक्तियोगो नपेक्षितः निरस्य सर्वतः सङ्गं येन त्वय्याविशेन्मनः श्रीभगवानुवाच कालेन नष्टा प्रलयेवाणीयं वेदसंहिता मया दो ब्रह्मणे प्रोक्ता धर्मो यस्यां मदात्मकः तेन प्रोक्ता च पुत्राय मनवे पूर्वजायसा ततो भिग्वादयो गृह्णन् सप्त ब्रह्म महर्षयः तेभ्यः पितृभ्यस्तत्पुत्रा देवदानवगुह्यकाः मनुष्यः सिद्धगन्धर्वा सविद्याधरचारणाः किं देवः किन्नरा नागा रक्षा किं पुरुषादयः बह्वयस्तेषां प्रकृतयो रजः सत्त्वतमो भुवः याभिर्भूतानि भिद्यन्ते भूतानां मतयस्तथा यथा प्रकृति सर्वेषां चित्रा वाचा स्रवन्ति एवं प्रकृतिवैचित्र्यात् भिद्यन्ते मतयो नृणां पारम्यपर्येण केषाञ्चित् पाखण्डमतयः परे मन्माया मोहितदिह पुरुषा पुरुषर्षभ श्रेयो वदन्त्यनेकान्तं यथा कर्म यथा रुचि धर्ममेके यशश्चान्ये कामं सत्यं दशं समम् अन्ये वदन्ति स्वार्थं वा ऐश्वर्यं त्यागभोजनम् केचित् यज्ञतपोदानं व्रतानि नियमान् यमान् आद्यन्तवन्त एवैषां लोकः कर्म विनिर्मिताः दुःखोदर्कास्तमोनिष्ठा क्षुद्रानन्दासु चार्पिताः मय्यर्पितात्मनः सभ्या निरपेक्षस्य सर्वतः मयात्मना सुखं यत्तत् कुतः स्याद्विषयात्मनाम् आकिञ्चनस्य दान्तस्य शान्तस्य समचेतसः मया सन्तुष्टमनसः सर्वा सुखमया दिशः न पारमेष्ठ्यं न महेन्द्रधिष्ण्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा मय्यार्पितां मेच्छति मद्विनान्यात् न तथा मे प्रियतम आत्मयोनिर्न शङ्करः न च सङ्कर्षणो नेशिर्नैवात्मा च यथा भवान् निरपेक्षं मुनिशान्तं निर्वैरं समदर्शनम् अनुवृज्याम्यहं नित्यं पूये यत्यं घृणेर्नुभिः निष्किञ्चिना मय्यनुरक्तचेतसः शान्ता महान्तोऽखिलजीववत्सलाः कामेर न लब्धधियो जुषन्ति यत्तन्नेरपेक्षं न विदुः सुखं मम बाध्यमानोऽपि मद्भक्तो विषये रजितेन्द्रियः प्रायः प्रालग्भया भक्त्या विषये नाभिभूयते यथाग्नेशो समृद्धार्चेः करोत्येधांसि भस्मसात् तथा मद्विषया भक्तिर्बुद्धेनाञ्चीकृतस्नशः न साधयति मां योगो न साङ्ख्यं धर्म उद्धव न स्वाध्यस्तपस्त्यागो यथा भक्तिर्ममोर्जिता भक्त्याहमेकया ग्राह्या श्रद्धयात्मा प्रियः सतां भक्तिः पुनातिमुन्निष्ठा स्वपगानापि सम्भवात् धर्मः सत्यदयोपेता विद्या वा तपसान्विता
मद्भक्त्यापेतमात्मानं न सम्यक् प्रपुनाति हि कथं विनारो महर्षं द्रवता चेतसा विनानन्दाशु कलया शुद्धये भक्त्या विनाशयः वाग्गद्गदा द्रवते यस्य चित्तं रुदस्य भीक्ष्णं हसति क्वचिच्च विलज्ज उद्गायति नित्यते च मद्भक्तियुक्तो भुवनं पुनाति यथाग्निना हेममलं जहाति मातं पुनः स्वं भजते च रूपम् आत्मा च कर्मानुशयं विधूय मद्भक्तियोगेन भजत्यधो माम् यथा यथात्मा परिमिज्यतैषो मत्पुण्यगाथा श्रवणाभिधाने तथा तथा पश्यति वस्तु सूक्ष्मं चक्षुर्यथैवाञ्चन संप्रयुक्तम् विषयान्ध्यायतश्चित्तं विषयेषु विषज्यते मामनुस्मरतश्चित्तं मय्येव प्रविलीयते तस्मादसदविध्यानं यथा स्वप्नमनोरथं हित्वा मयि समाधस्त्वा मनो मद्भावभावितं स्त्रीणां श्रीसङ्गिनां सङ्गं त्यक्त्वा दूरत आत्मवान् क्षेमे विव्यक्ति आसीनश्चिन्तयेन्मामतन्द्रितः न तथास्य भवेत् क्लेशो बन्धश्चान्यप्रसङ्गतः योषित् सङ्गात् यथा पुंसो यथा तत्सङ्गति सङ्गतः उद्धव उवाच यथा त्वामरविन्दाख्या यादृशं वा यदात्मकं ध्यायेयन्मुमुक्षुर्तेन्मे ध्यानं त्वं वक्तुमर्हसे श्रीभगवानुवाच सम आसन् आसिनः समकायो यथा सुखं हस्तावुत्सङ्ग आधाय स्वानासाग्रकृते क्षणः प्राणस्य शोधयेर्मार्गं पूरकुम्भकरैचकैः विपर्ययेणापि शनैर्लभ्यसे निर्जितेन्द्रियः हृद्यविच्छिन्नमोङ्कार घण्टानादं विषोणवत् प्राणेनोदैर्य तत्राथ पुनः संवेशयत्स्वरम् एवं प्रणवसंयुक्तं प्राणमेव समभ्यसेत् दशकृत्वस्त्रिवशनं मासाधरवाग्जितानिलः हितपुण्डरीकमन्तस्थ मूर्ध्वनालमधोमुखं ध्यात्वोर्ध्वमुखमुन्निद्रामष्टपत्रं सकर्णिकं कर्णिकायां न चेत्सूर्य सोमाग्निनुत्तरोत्तरं वह्निमध्ये स्मरेद्रूपं ममेतध्यानमङ्गलं समं प्रशान्तं सुमुखं दीर्घचारुचतुर्भुजं सुचारु सुन्दरग्रीवं सुकपोलं शुचिस्मितं समानकर्णविन्यस्तः स्फुरन्मकरकुण्डलं हेम्बाम्बरं घनश्यामं श्रीवत्सश्रीनिकेतनं शङ्खचक्रगदा पद्मवनमाला विभूषितं नूपुरैर्विलसत्पादं कौस्तुभयप्रभयायुतं द्युमत्किरीटकटकपटिसूत्राङ्गदायुतं सर्वाङ्गसुन्दरं हृद्यं प्रसादासुमुखे क्षणं सुकुमारामविद्याधेत् सर्वाङ्गेषु मनोदधात् इन्द्रियाणीन्द्रियार्थेभ्यो मनसा कृष्य तन्मनः बुद्ध्वा सारथिना धीरा प्रणयेन्मयि सर्वतः तत्सर्वव्यापकं चित्तम् आकृष्येकत्र धारयेत् नान्यानि चिन्तयेत् भूया सुस्मितं भावयेन्मुखं तत्र लब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तच्च त्यक्त्वा मदारोह न किञ्चिदपि चिन्तयेत् एवं समाहितमतिर्मामेवात्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषसंयुतं ध्याने नित्यं सुतीव्रेण युञ्जतो योगिनो मनः संयास्त्यासु निर्वाणं द्रव्यज्ञानक्रियाभ्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 14 अथ 15 श्रीभगवानुवाच जितेन्द्रियस्य युक्तस्य जितस्वास्थ्यस्य योगिनः मयि धारयतश्चेत उपतिष्ठन्ति सिद्धयः उद्धव उवाच कया धारणया का स्वित् कथं स्वित्सिद्धिरच्युत कति वा सिद्धयो ब्रूहि योगीनां सिद्धिदो भवान् श्रीभगवानुवाच सिद्ध्योष्टादश प्रोक्ता धारणायोगपारगे तासामष्टो मत्प्रधाना दशैव गुणहेतवः अणिमा महिमा मूर्तेर्लघिमा प्राप्तिरिन्द्रियेः प्राक्रम्यं श्रुतदिष्टेषु शक्तिप्रेरणमिशीषिता गुणेष्वसङ्गो वशिता यत्कामस्तदवश्यते एतामे सिद्धयः सौम्या अष्टावोत्पत्तिकामताः
अनुर्मिमत्वं देहेऽस्मिन् दूरश्रवणदर्शनं मनोजवः कामरूपं परकायप्रवेशनं स्वच्छमृत्युर्देवानां सह क्रीडानुदर्शनं यथा सङ्कल्पसंसिद्धिर् आज्ञा प्रतिहता गतिः त्रिकालज्ञत्वमद्वन्द्वं परिचित्ताद्यभिज्ञता अग्न्यर्काम्बुविषादीनां प्रतिष्ठम्भोपराजयः एताच्चोद्देशतः प्रोक्ता योगधारणसिद्धयः यया धारणया या स्यात् यथा वाचान्निबोध मे भूतसूक्ष्मात्मनि मयि तन्मात्रं धारयन्मनः अणिमानं ममाप्नोति तन्मात्रपाशको मम महत्यात्मन्मयि परे यथा संस्थं मनोदधात् महिमानं ममाप्नोति भूतानां च पृथक् पृथक् परमाणुमये चित्तं भूतानां मयिरञ्जयन् कालसूक्ष्मार्थतां योगे लघिमानं ममाप्नुयात् धारयन्मय्यहं तत्त्वे मनोवैकारिकेऽखिलं सर्वेन्द्रियाणामामत्वं प्राप्तिं प्राप्नोति मन्मनाः मय्यत्यात्मनि यः सूत्रे धारयेन्मयि मानसं प्रागम्यं पारमेष्ठ्यं मे विन्दते व्यक्तजन्मनः विष्णोत्रैधीश्वरे चित्तं धारयेत्कालविग्रहे स ईशित्वमवाप्नोति क्षेत्रक्षेत्रज्ञचोदनाम् नारायणे तुरीयाख्ये भगवच्छब्दशब्दिते मनोमय्या ददद्योगे मद्धर्मः वशिताम्यात् निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः परमानन्दमाप्नोति यत्र कामो वसीयते श्वेतद्वीपपतो चित्तं शुद्धे धर्ममये मयि क्षारयच्छ्वेततां याति चतुर्मिर्हितो नरः मय्यकाशात्मनि प्राणे मनसा घोषमुद्वहन् तत्रोपलब्ध्वा भूतानां हंसो वाचा शृणोत्यसौ चक्षुस्वश्चरे संयोज्य तश्चारामपि चक्षुषे मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मनोमयी सुसंयोज्य देहं तदनुवायुना मद्धारणानुभावेन तत्रात्मा यत्र वै मनः यदा मन उपादाय यद्यद्रूपं बुभूषते तत्तद्भवेन्मनोरूपं मद्योगबलमाश्रयः परकायं विशंसिद्ध आत्मानं तत्र भावयेत् पिण्डं हित्वा विशेत् प्राणो वायुभूता तडङ्घ्रिवत् पार्ष्ण्यापीड्यकुदं प्राणं मधुरः कण्ठमूर्धसु आरोप्य ब्रह्मरन्ध्रेण ब्रह्मनित्योऽसिजेन्तनुम् विहरिष्यन् सुराक्रीडे मस्तं सत्त्वं विभावयेत् विमानेनोपतिष्ठन्ते सत्त्ववृत्तिः सुरस्त्रियः यथा सङ्कल्पयद्बुद्ध्वा यथा वा मत्सरः पुमान् मयि सत्ये मनोयूजस्तथा तत्समुपाश्नुते यो वै मदभावमापन्न ईशितुर्वशितुः पुमान् कुतश्चिन्न विहन्येत तस्य चाज्ञा यथा मम मदभक्त्या शुद्धसत्त्वस्य योगिनो धारणाविदः तस्य त्रैलोकिके बुद्धिर्जन्म मृत्युपबृंहिता अज्ञादिभिर्न हन्येत मुनिर्योगमयं वपुः मद्योगाशान्तचित्तस्य यदा सामुदकं यथा मद्विभूतिरभिध्यायन् श्रीवत्शास्त्रविभूषिताः ध्वजातपत्रव्यजनेः स भवेद पराजितः उपासकस्य मामेवं योगधारणया मुनेः सिद्धया पूर्वकथिता उपतिष्ठन्त्यशेषतः जितेन्द्रियस्य दान्तस्य जितश्वासात्मनो मुनेः मद्धारणां धार्यतः कासा सिद्धिषु दुर्लभा अन्तरायान् वदन्त्येता युञ्जतो योगमुत्तमम् मया सम्पद्यमानस्य कालक्षपणहेतवः जन्मोषधि तपो मन्त्रेर्यावतीरिः सिद्धयः योगेनाप्नोति तः सर्वा नान्यर्योगगतिं व्रजेत् सर्वासामपि सिद्धीनां हेतुः पतिरहं प्रभुः अहं योगस्य साङ्ख्यस्य धर्मस्य ब्रह्मवादिनाम् अहमात्मान्तरो बाह्यो नावृतः सर्वदेहिनां यथा भूतानि भूतेषु बहिरन्तः स्वयं यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 15 अथ 16 उद्धव उवाच त्वं ब्रह्म परमं साक्षात् नादन्त्यमपाभृतं सर्वेषामपि भावानां
त्राणस्थित्यपयोद्भवः उच्चावचेषु भूतेषु दुर्गेयमकितात्मभिः उपासते त्वां भगवन् यथा तथ्येन ब्राह्मणाः येषु येषु च भावेषु भक्त्या त्वां परमर्शयः उपासिनाः प्रपद्यन्ते संसिद्धिं तद्वदस्व मे गूढश्चरसि भूतात्मा भूतात्मां भूतभावनः न त्वां पश्यन्ति भूतानि पश्यन्तं मोहितानि तै यः काश्च भूमो दिवि वैरसायां विभूतयो दिक्षु महाविभूते तामय्यमाख्याह्यनुभावितास्ते नमामि ते तीर्थपदाङ्घ्रिपद्मम् श्रीभगवानुवाच एवमेतदहं पृष्टः प्रश्नं प्रश्नविदाम्बर ययुत्सुना विनशने सपत्नेत् अर्जुनेन वै ज्ञात्वा ज्ञातवधं गर्ह्यम् अधर्मं राज्यहेतुकं ततो निवृत्तो हन्ताहं हतो यामिति लौकिकः स तदा पुरुषव्याघ्रो युक्त्या मे प्रतिबोधितः अभ्यभाषत मामेवं यथा तं रणमूर्धने अहमात्मोद्भवामीशां भूतानां सुहृदीश्वरः अहं सर्वाणि भूतानि तेषां स्थित्युद्भवाप्ययः अहं गतिर्गतिमतां कालः कलयतामहं गुणानां चाप्यहं साम्यं गुणिन्योत्पत्तिको गुणः गुणिनाप्यहं सूत्रं महतां च महानहं सूक्ष्माणामप्यहं जीव दुर्जयानामहं मनः हिरण्यगर्भो वेदानां मन्त्राणां प्रणवस्त्रिवेत् अक्षराणामकारोऽस्मि पदानि छन्दसामहम् इन्द्रोऽहं सर्वदेवानां वसुनामास्मि हव्यवान् आदित्यानामहं विष्णु रुद्राणां नीललोहितः ब्रह्मर्षीणां भिगुरहं राजर्षीणामहं मनः देवर्षीणां नारदोऽहं हविर्धान्यास्मि धेनुषु सिद्धेश्वराणां कपिलः सुपर्णोऽहं पततॄणां प्रजापतीनां दक्षोऽहं पितॄणामहमर्यमा मां विद्धयुद्धवदैत्यानां प्रह्लादामसुरेश्वरं सोमं नक्षत्रोषधीनां धनेशं यक्षरक्षसाम् ऐरावतं गजेन्द्राणां यादसां वरुणं प्रभुं तपतां द्युमतां सूर्यं मनुष्याणां च भूपतिम् उच्चैःस्रावस्तुरङ्गाणां धातूनामस्मि काञ्चनं यमः संयमतां चाहं सर्पाणामस्मि वासुकिः नागेन्द्राणामनन्तोऽहं मृगेन्द्रः शृङ्गिदष्टिणाम् आश्रमाणामहं तुर्य वर्णानां प्रथमो नघ तीर्थानां स्रोतसां गङ्गा समुद्रः सरसामहम् आयुधानां धनुरहं त्रिपुरघ्नो धनुस्मतां धिष्ण्यानामस्म्यहं मेरुर्गहानानं हिमालयः वनस्पतीनामस्वत्थ औषधीनामहं यवः पुरोधतां वसिष्ठोऽहं ब्रह्मस्थ्यानां बृहस्पतिः स्कन्दोऽहं सर्वसेनान्याम् अग्रण्यां भगवानजः यज्ञानां ब्रह्मयज्ञोऽहं व्रतानां विहिसन्नमा वायव्यज्ञर्काम्बुगात्मा शुचीनामप्यहं शुचिः योगो नामातसंरोधो मन्त्रोऽस्मि विजिगीषताम् आन्वीक्षिके कौशलानां विकल्पख्यातिवादिनां स्त्रीणां तु शतरूपाहं पुंसां स्वायम्भुवो मनुः नारायणो मुनीनां च कुमारो ब्रह्मचारिणां धर्माणामस्मि सन्न्यासः क्षेमाणामा बहिर्मतिः गुह्यानां शून्यतां मौनं मिथुनानामजस्त्वहं संवत्सरोऽस्म्यनिमिषां मृतूनां मधुमाधवौ मासानां मार्गशीर्षोऽहं नक्षत्राणां तथाभिजित् अहं युगानां च कृतं धीराणां देवलोसितः द्वैपायनोऽस्मि व्यासानां कवीनां काव्य आत्मवान् वासुदेवो भगवतां त्वं तु भागवते स्वहं किं पुरुषाणां हनुमान् विद्याधाणां सुदर्शनः रत्नानां पद्मरागोऽस्मि पद्मकोशः सुपेशसां कुशोऽस्मि दर्भजातीनां गव्यमाज्यं हविस्वहं व्यवसायिनामहं लक्ष्मीः कितवानां छलग्रह तितिक्षास्मि तितिक्षूणां सत्त्वं सत्त्ववतामहम् अजोसहो बलवतां कर्माहं विद्धि सात्वतां सात्वतां नवमूर्तीनां
अदुमूर्तिरहं परा विश्वावसो पूर्वचित्तिर्गन्धर्वाप्सरसामहं भूधराणामहं स्थैर्यं गन्धमात्रमहं भुवः अपां रसश्च परमस्तेजस्थीनां विभावसुः प्रभाः सूर्येन्दुताराणां सप्तोऽहं नभसः परः ब्रह्मण्यां बलिरहं वीराणामहमर्जुनः भूतानां स्थितिरुत्पत्तिरहं वै प्रतिसङ्गमः गतत्युक्तुः सर्वोपादान् नानन्दस्पर्शलक्षणम् आस्वादश्रुत्यवघ्राणमहं सर्वेन्द्रियेन्द्रियं पृथिवी वायुराकाश आपो ज्योतिरहं महान् विकारः पुरुषो व्यक्तं रजसत्त्वं तमः परम् अहमेतत् प्रसङ्ख्यानं ज्ञानं तत्त्वविनिश्चयः महेश्वरेण जीवेन गुणेन गुणिना विना सर्वात्मनापि सर्वेण न भावो विद्यते क्वचित् संख्यानं परमाणूनां कालेन क्रियते मया न तथा मे विभूतीनां सृजतोऽन्यानि कोटिशः तेजः श्रीकीर्तिरैश्वर्यं हृष्ट्यागः सौभगं भगः वीर्यं तितिक्षा विज्ञानं यत्र यत्र समेंशकः एतास्ते कीर्तिताः सर्वाः संक्षेपेण विभूतयः मनोविकारा एवैते यथा वाचाभिधीयते वाचं यच्छ मनो यच्छ प्राणान् यच्छेन्द्रियाणि च आत्मानामात्मना यच्छ न भूयः कल्पसे ध्वने यो वै वाङ्मनसि सम्यक् संयच्छन् धिया यतिः तस्य व्रतं तपोदानं स्रवत्यामघटाम्बुवात् तस्मान्मनोपचः प्राणान् नियच्छे मत्परायणः मद्भक्तियुक्तया बुद्ध्या ततः परिसमाप्यते इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् 11 स्कन्धे 16 अथ 17 उद्धव उवाच यस्त्वयाभिहितः पूर्वं धर्मस्तद्भक्तिलक्षणः वर्णासमाचारवतां सर्वेषां द्विपदामपि यथानुष्ठीयमानेन त्वयि भक्तिर्नृणां भवेत् स्वधर्मेणारविन्दाक्ष तत्समाख्यातुमर्हसि पुरा किल महाबाहो धर्मं परमकं प्रभो यत्तेन हंसरूपेण ब्रह्मणेभ्यः तथा माधव स इदानीं सुमहता कालेनामित्रकर्षण न प्रायो भविता मर्त्यर्लोके प्रागनुशासितः वक्ता कर्ता विता नान्यो धर्मस्याच्युत्तते भुवि सभायामपि वैरिच्यां यत्तमूर्तिधरा कलाः कर्ता वित्रा प्रवक्त्रा च भवता मधुसूदन यक्ते महीतले देव विनष्टं कः प्रवक्षते तत्त्वं न सर्वधर्मज्ञ धर्मस्तद्भक्तिलक्षणः यथा यस्य विधीयेत तथा वर्णय मे प्रभो श्रीशुक उवाच इत्थं स्वयभूत्य मुख्येन पृष्टः स भगवान् हरिः प्रीताक्षेमाय मर्त्यानां धर्माणाः सनातनाम् श्रीभगवानुवाच धर्म्य एष तव प्रश्नो नैश्रेयस्करो नृणां वर्णासमाचारवतां तमुद्धव निबोध मे आदौ कृतयुगे वर्णो नृणां हंस इति स्मृतः कृत्यकृत्यः प्रजाजात्या तस्मात् कृतयुगं विदुः वेदः प्रणव एवाग्रे धर्मोऽहं वृषरूपधृक् उपासते तपोनिष्ठो हंसं मां मुक्तिकिल्बिषाः त्रेतामुखे महाभाग प्राणान्मे हदयात्रयी विद्या प्रादुर्भूतस्य अहमासं त्रिविन्मुखः विप्रक्षत्रियद्वित्शूद्र मुखबाहुरुपादजाः वैराजात् पुरुषात् जाता य आत्माचारलक्षणाः गृहाश्रमो जघ्नतो ब्रह्मचर्यं हृदो मम वक्षस्थानाद्वने वासो न्यासः शीर्षाणि संस्थितः वर्णानामाश्रमाणां च जन्मभूम्यनुसारिणी आसन् प्रकृतयोन्नृणां नीचैर्नीचोत्तमोत्तमाः शमोदमस्तपः शौचं सन्तोषक्षान्तिरार्जवम् मदभक्तिश्च दया सत्यं ब्रह्मप्रकृतयस्त्विमाः तेजो बलं धृतिशौर्यं धृतिक्षौदार्यमुद्यमः स्थैर्यं ब्रह्मण्यतैश्वर्यं क्षत्रप्रकृतयस्त्विमाः आस्तिक्यं दाननिष्ठा च अदम्भो ब्रह्मसेवनं
अतुष्टिरथोर्पचयेत् वैश्यप्रकृतयस्तिमाः शुश्रूषणं द्विजगवां देवानां चाप्यमायया तत्र लब्धेन सन्तोषः शूद्रप्रकृतियस्तिमाः अशोचमनितं स्थेयं नास्तिक्यं शुष्कविग्रहः कामः क्रोधश्च तर्षश्च स्वभावोऽन्ते वशायिनाम् अहिंसा सत्यमस्तेयं कामक्रोधलोभता भूतप्रियतिहेता च धर्मोऽयं सार्ववर्णिकः तृतीयं प्राप्य नूपूर्व्या जन्मोपनयनं द्विज वसन गुरुकुले दान्तो ब्रह्माधीत चाहुतः मेखलाजिनदण्डाक्ष ब्रह्मसूत्रकमण्डलून् जलितो धोत तद्वासो रक्तपीठः कुशान् दधत् स्नानभोजन होमेषु जपोच्चारे च वाग्यतः न छिन्द्यानन्न खरोमाणि कक्षोपस्थगतान्यपि रेतो नावकरे जातो ब्रह्मव्रतधरः स्वयम् अवकीर्णवगाहप्सो यथा सुस्त्रीपदिं जपेत् अज्ञर्काचार्य गोविप्र गुरुवृद्धसुराच्छुचिः समाहिता उपासीता सन्धे च यद्वाग्जपन् आचार्यं मां विजानीयान् नावमन्येत कर्हिचित् न मत्यर्बुद्ध्या सूयेत् सर्वदेवमयो गुरुः सायं प्रातरुपानीय भैक्यं तस्मै निवेदयेत् याचन्यद्रप्यनुज्ञातम् उपयुञ्जीत संयतः शुश्रूमाणात् आचार्यं यदोपासीदनीचवत्